विद्यांच अविद्यांच यस्तद्वेदो भयं सः अविद्यया मृत्युं तीर्त्वा विद्यया तमश्नुते इति तथा च श्रुत्यन्तरम् इत्यनेन किमुच्यते तत्र कर्माङ्गकात् ज्ञानात् अपवर्गः भवति इत्यत्र श्रुत्यन्तरम् यथापर्यन्तं साधनसप्तक अनुगृहीतस्य ज्ञानस्य मोक्षसाधनत्वम् उक्तम् साधनसप्तकम् इत्यनेन वर्णाश्रमधर्माः सर्वेपि सङ्गृहीताः तत्रैव क्रिया इति शब्दः वर्तते क्रियावानेष ब्रह्मविदां वरिष्ठा इति वाक्यमपि तत्र उपात्तं साधनसप्तकम् इत्यनेन नित्यनैमित्तिक धर्माः वर्णाश्रमधर्माः सर्वेपि सङ्गृहीताः एवञ्च कर्माङ्गकात् उपासनात् मोक्षो भवति इति सिद्धान्ते सति तत्र श्रुत्यन्तरमपि प्रमाणयति विद्यांच अविद्यांच यस्तद्वेद उभयं सः यः जनः विद्याम् अविद्यांच सः यः वेद सः वेद इत्यत्र यः सः वेद समुच्चित्य जानाति इदं वाक्यं किमर्थं भाष्यकारेण अत्र उपात्तम् इति चेत् विद्यांच अविद्यांच यस्तद्वेदो भयं सः इति वाक्यं यादवप्रकाशेन समुच्चयवादस्य उपोद्बलकत्वेन गृहीतं सा व्याख्या न स्वीकार्या इति भगवतः अभिप्रायः विद्यांच अविद्यांच यस्तद्वेद उभयं सः यः उभयं सः जानाति उभयं ज्ञातव्यम् इत्यनेन किम् अस्माकं सिद्धान्ते उपकारः कः उपकारः इति चेत् ऐक्यशास्त्रेण लब्धम् अविद्या नाम कर्म अविद्या नाम कर्म विद्या नाम उपासना अविद्या नाम कर्म इत्युक्तौ कर्मशब्देन किम् उच्यते पुण्यपापे यदि उच्येते कर्मशब्देन तर्हि अस्मत् सिद्धान्ते कः उपकारः अनेन वाक्येन अस्माकं सिद्धान्तः कर्म ब्रह्म मीमांसयोः ऐक्यशास्त्रीयम् इति तत्र कथम् उपयुज्यते इति चेत् अनभिसंहितफलं कर्म अनुष्ठितं चेत् यद्भवति तत्र अनभिसंहितफलं कर्म अनुष्ठितं चेत् पुण्यं भवति पुण्यम् इत्यपि नोच्यते अथवा पुण्यं भवति इति उच्यते तदेव अत्र अविद्या शब्देन उच्यते अनभिसंहितफलस्य कर्मणः ज्ञानं विना विद्यांच अविद्यांच यः उभयं सः वेद इति कथं वक्तुं शक्यते ज्योतिष्ठोमदि यागः सः यागः नित्ययागः सः यागः नैमित्तिकोऽपि भवति सः यागः काम्योऽपि भवति मुमुक्षुणा किं कर्तव्यं ज्योतिष्ठोमादि यागस्य अनुष्ठानं फलाभिसन्धानं विना कर्तव्यं फलाभिसन्धानं विना क्रियते वा फलाभिसन्धानेन क्रियते वा अनुष्ठानप्रकारस्तु एक एव सः अनुष्ठानप्रकारः ज्ञातव्यश्चेत् पूर्वमीमांसाध्ययनं विना न सम्भवति एवञ्च विद्यांच अविद्यांच विद्याम् उपासनम् अविद्याम् अनभिसंहितफलकर्मणा यज्जायमानम् अथवा अनभिसंहितफलं कर्म इत्येव उच्यते पुण्यमित्यपि मास्तु तथैव भाष्यकृता व्याख्यानमपि
वर्णाश्रम विहितं कर्म इति व्याख्यातम्। अत्र अविद्या शब्दाभिहितं वर्णाश्रम विहित कर्म अनभिसंहित फलम् तत्कर्म उपासनञ्च यः सः वेद इत्यनेन ऐक्यशास्त्र्यं लभ्यते इति स्थितिः। अविद्यया मृत्युं तीर्त्वा अनन्तरं किं करोति? अनभिसंहितफलेन कर्मणा अनुष्ठितेन मृत्युं ज्ञानोत्पत्ति विरोधी प्राचीनं कर्म तीर्त्वा अपोह्य। विद्यया उपासनेन अमृतं ब्रह्म अश्नुते प्राप्नोति इत्यर्थः। मृत्युं तीर्त्वा इत्यत्र मृत्युशब्देन कर्म उच्यते। तत्र कर्मशब्दार्थः ज्ञानोत्पत्ति विरोधी पुण्यपाप जातम्। तत्र कर्मशब्दः। अविद्या इत्यत्र कर्मशब्दः भाष्यकारेण प्रयुक्तः। तत्र कर्मशब्दः अनुष्ठानपरः, अनुष्ठेयपरः। तथा च पश्यन्तु, विद्यांच अविद्यांच यः तद् वेद उभयं सः। अविद्यया मृत्युं तीर्त्वा इत्यस्ति। अत्र व्याख्यानकारे उक्तम् अत्र अविद्या शब्दाभिहितं वर्णाश्रम विहितं कर्म अत्र इति अस्ति। अत्र नाम एतत् श्रुतिवाक्ये इत्यर्थः। अन्यत्र अविद्या शब्दस्य अन्यः अर्थः भवितुमर्हति। अविद्या नाम अज्ञानम्, अविद्या च विद्यालिङ्गम्। अविद्या इति शास्त्रान्तरे अविद्या शब्दः भ्रमपर्यायतया प्रयुक्तः। अद्वैतिभिः अविद्या शब्दः पारिभाषिकः कश्चित् उक्तः, परन्तु अत्र श्रुतिवाक्ये अविद्या शब्दार्थः अत्र इत्यत्र श्रुतिवाक्ये अविद्या शब्दाभिहितं किं भवति? वर्णाश्रमविहितं कर्म। अविद्यया कर्मणा मृत्युं ज्ञानोत्पत्ति विरोधी प्राचीनं कर्म अपोह्य इत्यस्ति। अत्र कश्चन अंशः वक्तव्यः। अविद्यया कर्मणा मृत्युं ज्ञानोत्पत्ति विरोधी प्राचीनं कर्म तीर्त्वा इत्यस्ति। तीर्त्वा नाम तरति धातुः। तीर्त्वा न अपोह्य इति व्याख्यातं भगवता। एष सेतुः विधरणः येषां लोकानाम् असम्भेदाय इत्यस्ति। तत्र सेतुशब्दः उपनिषदि वर्तमानः सेतुशब्दः भाष्यकारेण तत्र प्रापकः इत्यर्थे प्रयुक्तः। प्रापकः इत्यर्थे वर्णितः। सेतुरिव सेतुः। सेतुः यथा कूलान्तरप्रापकः तद्वद् भगवान् कूलान्तरप्रापकः, स्वप्रापकः। कूलान्तरं न भगवदपेक्षया अन्यत् किञ्चित् अस्ति इति न मन्तव्यं। स्वप्रापकः इत्यस्ति। अन्यदपि व्याख्यानं कथमस्ति? सिनोतेः बन्धनार्थकत्वात् प्रापयति इत्यर्थः। अर्थस्तु एक एव, व्युत्पत्तिद्वयम्। सिनोति धातुः, धातोरर्थम् उक्त्वा अयं प्रापकः इति। सेतुरिव वा सेतुः इति अर्थवर्णनमपि कृतमस्ति। अस्तु, प्रकृते तीर्त्वा इत्यस्य अपोह्य इत्यर्थवर्णनं कृतम्। कषायपक्तिः कर्माणि ज्ञानं तु परमागतिः। कषाये कर्मभिः पक्वे ततो ज्ञानं प्रवर्तते इति स्मृतिः। कषायं नाम पापम्, कषायपक्तिः, कषायपाक साधनानि कर्माणि। कषायपाको नाम पापपाकः, पापनाशः। धर्मेण पापम् अपनुदति। पापनाश हेतो
कषाय पक्ति कर्माणि पापनाश हेतवः कर्माणि भवन्ति। ज्ञानं तु परमागतिः, ज्ञानं तु परमागतिः, परमागतिर्नाम परमगति साधनं। कषाये कर्मभिः पक्वे नष्टे ततो ज्ञानं प्रवर्तते इति। अतः तीर्त्वा इत्यस्य विनाश्य इत्यर्थवर्णनं कर्तव्यं प्रकृते। विद्यया ज्ञानेन अमृतं ब्रह्म श्रुते प्राप्नोति इत्यर्थः। अत्र कश्चित् प्रश्नः भवति, मृत्युतरण उपायः, मृत्युतरण उपायः, मृत्युर्नाम ज्ञानोत्पत्ति विरोधी कर्म, तस्य तरणार्थम् उपायः कः भवितुमर्हति? अविद्या। अविद्या का? विद्ये तरत् तदन्य तद्विरुद्ध तदभयावेशो नान्य। न्यायप्रकाशे इदं वाक्यमस्ति, तदन्य तद्विरुद्ध तदभयावेशो नान्य। विद्या भिन्नं। विद्या भिन्नं किं? विहितं कर्म, विहितं कर्म इव, काम्यं कर्म नास्ति। विहितं कर्म फलाभिसन्धिरहितं। तद् यथोक्तं इयाज सोऽपि सुबहून् यज्ञान् ज्ञानव्यपाश्रयः ब्रह्म विद्याम् अधिष्ठाय तर्तुं मृत्युम् अविद्यया इत्युक्तम्। तत्र कश्चिद् राजा, तस्य नाम केशिध्वजः इति। सः किं कृतवान्? श्रीविष्णुपुराणे अस्ति, इयाज सोऽपि सुबहून् यज्ञान् ज्ञानव्यपाश्रयः इति। ज्ञानव्यपाश्रयः आगमोत्थ ज्ञानवान्। आगमः न वेदः, वेदोत्थ ज्ञानवान् भूत्वा बहून् यज्ञान् सः इयाज। किमर्थम् इयाज? ब्रह्मविद्याम् अधिष्ठाय, ब्रह्मविद्यां साध्यत्वेन अवलम्ब्य मृत्युम् अविद्यया तर्तुम्। तस्य संकल्पः ब्रह्मविद्या मया साध्या, ब्रह्मविद्या मया साध्या चेत् मृत्योः तरणं कर्तव्यं, नाशः कर्तव्यः। मृत्युर्नाम ज्ञानोत्पत्ति विरोधी कर्म। ज्ञानोत्पत्ति विरोधी कर्मणो नाशः कर्तव्यः। नाशः केन कर्तव्यः? अविद्यया कर्तव्यः। किमर्थम् इदं पद्यम् अत्र उपात्तम् इति चेत्, तत्र तीर्त्वा इत्यस्य प्राप्य इत्यर्थवर्णनं न कर्तव्यम्, अपोह्य इत्यर्थवर्णनमेव कर्तव्यम्। प्राप्य इत्यर्थवर्णने स्मृति अनुग्रहोऽपि नास्ति इति वदति। स्मृतौ तर्तुं मृत्युम् अविद्यया इत्यस्ति। अविद्यया मृत्युं प्राप्तुम् इति अर्थवर्णने महान् दोषः। मृत्युं प्राप्तुमेव सः यज्ञान् करोति वा इति। ज्ञानविरोधि च कर्म पुण्यपापरूपम्। ज्ञानविरोधि कर्म किम् इति चेत्, पुण्यमपि ज्ञानविरोधि, पापमपि ज्ञानविरोधि। कुतः पापशब्देन पुण्यमुच्यते इति चेत्, मोक्षविरोधित्व अविशेषेण पुण्यस्यापि पापशब्दाभिधेयत्वम्। ब्रह्मज्ञानोत्पत्ति विरोधित्वेन अनिष्टफलतया उभयोरपि पापशब्दाभिधेयत्वम् इत्युच्यते। अयमाशयः यदि कश्चित् जनः स्वर्गार्थं पुत्रार्थं भूत्यर्थं यागादीन् अनुतिष्ठति, तर्हि किं भवति? तस्य तदेव भवति। पुनः
पुनर्जन्म भवति। इदानीं पश्यतु, पशुवर्थं कश्चित् यागमनुतिष्ठति, पशुफलं लभ्यते, पशु लब्धे पशुना तेन पुण्यं वा पापं वा कर्म आचरति, पुनः तस्य पुण्यं पापं वा भवति। अतः एतादृश पुण्यान्यपि पापशब्द अभिधेयान्येव मोक्षविरोधित्व अविशेष अनिष्टफलतया मोक्षविरोधित्वं ब्रह्मज्ञानोत्पत्तिविरोधित्वात्। ब्रह्मज्ञानं तु नोत्पद्यते यावत्पर्यन्तम् एतादृशचक्रे एव भवति, तस्य ब्रह्मज्ञानोत्पत्तिः न भवति। तदेव उपनिषदि उक्तं, न सुकृतं न दुष्कृतं सर्वे पाप्मानः अतः प्रलीयन्ते इति अस्ति, अतः प्रदूयन्ते इति अस्ति। न सुकृतं न दुष्कृतम् इत्युक्त्वा उभयोरपि सङ्ग्रहः कृतः, सर्वे पाप्मानः इति। यदि पाप्मशब्देन उभयोरपि ग्रहणं कृतं किल इति अत्र प्रश्नः। ज्ञानविरोधित्वं कथम् इति चेत् ज्ञानोत्पत्तिं प्रति सत्त्वम् अपेक्षितम्, तत्र शुद्धसत्त्वम् अपेक्षितम्। यदा ज्ञानशब्देन अस्माकं सिद्धान्ते किम् उच्यते, दर्शनसमानाकारज्ञानम् उच्यते। दर्शनसमानाकार उपासनं यदा दर्शनसमानाकारं भवति तदानीं मोक्षसाधनं निष्पन्नम् इत्यर्थः। दर्शनसमानाकारज्ञाननिष्पत्तिः ज्ञानोत्पत्तिः। तत् कदा भवति? यदा शुद्धसत्त्वं भवति। शुद्धसत्त्वं तु कदापि अस्मिन् अत्र भूलोके न भवति। शुद्धसत्त्वशब्दस्य श्रीवैकुण्ठमर्थः। तथापि शुद्धसत्त्वं नाम प्रायः रजस्तमसोः नाशः अपेक्षितः, सत्त्वस्य सर्वापेक्षया उत्कर्षः अपेक्षितः, तदानीमेव ज्ञानं जायते। तादृशशुद्धसत्त्वं प्रति विरोधि किम्? रजः तमो वा। तयोः विवृद्धिः यदि भवति तर्हि ज्ञानोत्पत्तिविरोधित्वम्। तयोः विवृद्धिः कथं भवति? यदि अयं काम्यकर्माणि अनुतिष्ठति तर्हि रजसः तमसो वा विवृद्धिः भवत्येव। पापं तावत् ज्ञानोदयविरोधी इति शास्त्रं वदति। एष एव असाधुकर्म कारयति तं यमधो निनीशति। अयमेव पुरुषः असाधुकर्म कारयति। अयमेव पुरुषः असाधुकर्म कारयति। अयमेव पुरुषः नाम भगवान्। तं यम् अधो निनीशति। यं पुरुषम् अधो निनीशति, अधः नेतुमिच्छति, ते असाधुकर्म कारयति। तेन किं ज्ञायते? अधो निनीशति। अधो निनीशति चेत् अधो निनीशति। किमर्थम् अधो निनीशति? असाधुकर्म कारयति। यम् असाधुकर्म कारयति तर्हि तेन किं भवति? अधो निनीशया असाधुकर्म कारयति। यदिच्छया यत् कार्यते तत्कारणं। स्वर्गेच्छया यागः क्रियते चेत् यागस्वर्गस्य कारणम्। अधो निनीशया किं कारयति? असाधुकर्म कारयति। तर्हि असाधुकर्म कारणम् अधो नयनं प्रति हेतुः। अधो नयनं प्रति हेतुः। तर्हि अधो नयनं नाम गत्यनुकूलव्यापारः। अधोगतिं प्रति असाधुकर्म कृतिः कारणम्। असाधुकर्म अनुष्ठानम् अधोगतिं प्रति कारणम्। अधोगतिः नाम एवमेव अधोगतिः। तदेव पापस्य च ज्ञानोदयविरोधित्वम् एष ह्येव असाधुकर्म कारयति इति श्रुतिसिद्धम्। अत्र एतत् श्रुतिविषये कश्चित् विचारः वर्तते। इयं श्रुतिः सर्वविषयिणी नास्ति। तत्र व्यक्तिविशेषविषयिणी इयं श्रुतिः इति परातु तच्छ्रुतेः इति इत्यत्र भाष्ये कथितमस्ति। रजस्तमसोः रजस्तमसोः यथार्थज्ञानावरणत्वं सत्त्वस्य च यथार्थज्ञानहेतुत्वं
भगवतैव प्रतिपादितं सत्त्वात् संजायते ज्ञानम् इत्यादिना। तत्र गीतायां यद्यद् उक्तमस्ति तत्सर्वम् अत्र नान्वेति इति न चिन्तनीयम्। गीतायाम् उक्तं सर्वमपि अत्र अन्वेति। गीताशास्त्रम् उपासनाशास्त्रम्, गीताशास्त्रं शरणागतिशास्त्रम् इति वयं वदामः, परन्तु गीतायाम् उपासनमेव उक्तमस्ति, भक्तिः उक्ता वर्तते। तथैव आळवन्दाश्रीसूत्रेषु वर्तते, भक्तिरेव तत्र प्रधानभूतः पदार्थः, तदर्थं समस्तं गीताशास्त्रम्। अतएव शरणागतिः गीताशास्त्रे भाष्यकारेण नोक्ता। शरणागतिः, या शरणागतिः इदानीं मोक्षसाधनत्वेन अस्माभिः विव्रियते, आचार्यैः विव्रियते, सा शरणागतिः तत्र न व्याख्याता भगवता। कुतः न व्याख्याता इति तत् उपासनशास्त्रम्। परन्तु सः अर्थः भाष्यकृत इष्टो न वा इति चेत् भाष्यकृतः परमेष्टः सः अर्थः, परन्तु तत्शास्त्रे व्याख्यानकाले भाष्यकारैः उपासनपरत्वेन व्याख्यानं कृतम्। अतश्च ज्ञानोत्पत्तये पापं कर्म निरसनीयम्, तन्निरसनञ्च अनभिसंहितफलेन अनुष्ठितेन धर्मेण, तथा च श्रुतिः धर्मेण पापमपनुवृत्ति। तदेवं ब्रह्मप्राप्तिसाधनं ज्ञानं सर्वाश्रमकर्मापेक्षम्, अतः अपेक्षितकर्मस्वरूपज्ञानं केवलकर्मणाम् अल्पास्थिरफलत्वज्ञानं च कर्ममीमांसाविषयमिति सैव अपेक्षिता ब्रह्मजिज्ञासाय पूर्ववृत्ता वक्तव्या। तत्र कश्चित् प्रश्नः, तदेवं ब्रह्मप्राप्तिसाधनं ज्ञानं सर्वाश्रमकर्मापेक्षम्। ब्रह्मप्राप्तिसाधनं ज्ञानं सर्व आश्रमकर्मापेक्षं वर्तते। कोऽर्थः? तत् एवम् इति। तद् एवं, तद् नाम तस्मादित्यर्थः। श्रुतिः, स्मृतिः, तद् अनुग्राहक उपपत्तिः, सूत्राणि, वाक्यं सर्वम् उक्तं किल। एतैः किं ज्ञातम् इति चेत् ब्रह्मज्ञानं, ब्रह्मप्राप्तिसाधनं ज्ञानं सर्व आश्रमकर्मापेक्षम्, सर्वाश्रमकर्मापेक्षम् इति। तत्र सर्वाश्रमकर्मापेक्षम् इति तु कृष्णभावात् तु गृहिणोपसंहारः इति सूत्रमस्ति। कृत्स्नेषु आश्रमेषु इयं विद्या वर्तते, सन्यासिनापि अधिकारः वर्तते, ब्रह्मचारिणोपि अधिकारः वर्तते। अतः अपेक्षितकर्मस्वरूपज्ञानम्, अपेक्षितं यद् कर्मस्वरूपं तज्ज्ञानं केवलकर्मणामल्पास्थिरफलत्वज्ञानं च कर्ममीमांसावधेयम्, कर्ममीमांसावधेयमिति सैव अपेक्षिता ब्रह्मजिज्ञासाय पूर्ववृत्ता वक्तव्या। सैव अपेक्षिता, का अपेक्षिता? कर्ममीमांसा अपेक्षिता, कर्ममीमांसा अपेक्षिता, सैव अपेक्षिता। सैव अपेक्षिता नाम सैव यतः अपेक्षिता, अतः ब्रह्मजिज्ञासाय पूर्ववृत्ता वक्तव्या। सा यतः अपेक्षिता, अतः सैव इत्यत्र हि शब्दः नास्ति, हेतुवाचकः शब्दो नास्ति, तथापि सैव अपेक्षिता ब्रह्मजिज्ञासायाः पूर्ववृत्ता वक्तव्या। अपि च नित्यानित्यवस्तुविवेकादयश्च ब्रह्ममीमांसाश्रवणमन्त्रेण न सम्पत्स्यन्ते। इदानीं नित्यानित्यवस्तुविवेकः, शमदमादिसाधनसम्पत्, इहामुत्रफलभोगविरागः, मुमुक्षुत्वञ्च इति साधनचतुष्टयम् उक्तम्। तत्र शमदमादिसाधनसम्पत् इति पृथक्। नित्यानित्यवस्तुविवेकेन किं भवति? इहामुत्रफलभोगविरागः भवति, अनन्तरं मुमुक्षुत्वं भवति। शमदमादिसाधनसम्पदपि अपेक्षिता वर्तते इति पूर्वं व्याख्यानं कृतमस्ति। तत्र वदति नित्यानित्यवस्तुविवेकादिश्च मीमांसाश्रवणमन्तरेण न सम्पत्स्यन्ते। नित्यानित्यवस्तुविवेकादयः
मीमांसाश्रवणं विना न सम्भवन्ति। मीमांसाश्रवणम् अत्यपेक्षितं वर्तते। कुतः इति वदति फल करण इति कर्तव्यता अधिकारिविशेषनिश्चयादृते कर्मस्वरूप तत्फल तत्स्थिरत्व आत्मनित्यत्वादीनां द्रवबोधत्वात्। पश्यन्तु, फलं तत्र भोगः फलम्, अत्र तु किं फलं? मोक्षः फलम्। करणम्, अत्र करणम् उपासनम्, तत्र करणं किं भवति? यागादिः इति कर्तव्यता, तत्र प्रयाजादिः इति कर्तव्यता, अत्र इति कर्तव्यता कर्मैव, अनभिसंवितकर्मैव। तत्तु व्याख्याने उक्तं साधनसप्तकम् इति। साधनसप्तकम् इति इतोपि स्पष्टम्। अधिकारिविशेषः, तत्र मुमुक्षुः अधिकारी, अत्र मुमुक्षुः अधिकारी। कर्मस्वरूप तत्फल तत्स्थिरत्व अस्थिरत्व आत्मनित्यत्वादीनां द्रवबोधत्वात्। पश्यन्तु, कर्मस्वरूपं तस्य फलं तस्य स्थिरत्वं वा अस्थिरत्वं वा आत्मा नित्यत्वं वा आत्मनः अनित्यत्वं वा इत्यादि विचारः। तत्फल तत्स्थिरत्व अस्थिरत्वादीनां इत्यस्ति। तत्फलस्थिरत्वे इति मोक्ष अभिप्रायेण उक्तमस्ति। कर्मफलं किमपि स्थिरं नास्ति। एवञ्च किम् आयाति? नित्यानित्यवस्तुविवेकः भवेत् चेत् नित्यानित्यवस्तुविवेकार्थमपि कर्ममीमांसा कर्तव्या वर्तते इति। अद्वैतिनः वदेयुः नित्यानित्यवस्तुविवेकादीनां सिद्धिः कर्ममीमांसया भवति। अहं स्वीकरोमि, वयं स्वीकुर्मः, परन्तु कर्ममीमांसैः भवति इति नास्ति। केनचित् पुरुषेण उक्ते इदं सर्वम् अनित्यं, तत्र ब्रह्मैव नित्यं, मोक्षः एव नित्यः इति केनचित् पुरुषेण उपदिष्टे, तदानीमपि नित्यानित्यवस्तुविवेकः भवितुमर्हति किल इति अद्वैतिनः ब्रूयुः। तदर्थम् उपरितनपङ्क्तिः। येषां साधनत्वञ्च विनियोगावसेयम्। अस्तु, नित्यानित्यवस्तुविवेकादीनां साधनत्वं कथं ज्ञायते? विनियोगेन ज्ञायते। विनियोगो नाम अंगत्वेन अन्वयः इति वयं वदामः, परन्तु अत्र भाष्यकारैः विनियोग अवसेयम् इत्युक्तत्वात् विनियोगशब्दः अंगत्वेन ज्ञापनम् इति व्याख्यातम्। अंगत्वेन ज्ञापनम्, येषां विनियोगः नाम अंगत्वेन ज्ञापनम्। अंगत्वेन ज्ञापनं यदस्ति तेन साधनत्वम् अवसेयम्। येषां साधनत्वञ्च विनियोगावसेयम्। विनियोगः कथं लभ्यते? अंगत्वेन। अत्र पश्यन्तु, अत्र विनियोगशब्दः अंगत्वेन अन्वयः इति। विनियोगः अंगत्वेन अन्वयः कथं ज्ञायते? श्रुतिलिङ्गादिभ्यः षट् प्रमाणेभ्यः स च विनियोगः तार्तीयः। तार्तीयो नाम तृतीयाध्याये अथातशेषलक्षणम् इति तृतीयाध्याये उक्तः। अत्र श्रुतप्रकाशिकायां 12 अध्यायानामपि संग्रहः कृतः वर्तते। 12 अध्यायानामपि विशेषतः निरूपणं भावप्रकाशिकायां कृतं वर्तते। उद्गीतादि उपासनानि कर्मसमृद्ध्यर्थान्यपि ब्रह्मदृष्टिरूपाणि ब्रह्मज्ञानापेक्षाणि इति इहैव चिन्तनीयानि। किमर्थम् अत्र टीकायां 12 संग्रहः कृतः इति चेत् अत्र ब्रह्मविचारं कर्तुं यः यतते तेन पूर्वं कर्मविचारः कर्तव्यः वर्तते। कर्मविचारं विना ब्रह्मविचारः कर्तुं न शक्यते इति स्थितिः। कर्मविचाराभावे ब्रह्मविचारः कर्तुं न शक्यते इति स्थितिः। तर्हि जनाः प्रायः कर्मविचारम् अकृत्यैव ब्रह्मविचारे यतन्ते इति चेत् तत्र समाधानम् उक्तं कालक्षेप अक्षमत्वात् कतिचन कृतिनः शीघ्रमन्ते रमन्ते इत्युक्तम्। परन्तु
कर्मज्ञानं विना ब्रह्मज्ञानं न भवति इति सिद्धं। तदर्थम् अत्र परिचयः कर्तव्यः। ग्रन्थारम्भे यत्र अपेक्षा वर्तते तत्र प्रसङ्गादि यत् सर्वं लिख्यते चेत् उपरिजनग्रन्थे क्लेशः न भवति इति मनसि निधाय टीकाकारैः तत्र संग्रहेण पूर्वमीमांसा अध्यायार्थः उक्तः। पूर्वपक्षिणा उक्तम् उद्गीथाद्युपासनानि ब्रह्मविचारे सन्ति, परन्तु तानि साक्षात् संगतानि न भवन्ति इति। सतो न साक्षात् संगतः इत्युक्तम्। तत्र समाधानम् उच्यते उद्गीथाद्युपासनानि कर्मसमृद्ध्यर्थान्यपि कर्मसमृद्ध्यर्थानि अत्र साक्षात् न संगतानि, परन्तु ब्रह्मदृष्टिरूपाणि। ब्रह्मदृष्टि किं भवति, उद्गीथं ब्रह्मत्वेन उपासीत, उद्गीथादि उपासनानि उद्गीथप्रभृति तत्र उपासनानि भवन्ति। तानि उपासनानि ब्रह्मदृष्टिरूपाणि। दृष्टिर्नाम आहार्यज्ञानम्। ब्रह्मदृष्टिरूपाणि नाम ब्रह्मत्वप्रकारक आहार्यज्ञानम्। ब्रह्मत्वप्रकारक आहार्यज्ञानरूपाणि उद्गीथ उपासनानि इत्युक्तौ तर्हि ब्रह्मज्ञानम् अपेक्षितं किल। रजतत्वप्रकारकज्ञानम् मया ज्ञातव्यं चेत् देवदत्तस्य इदमर्थविशेष्यक रजतत्वप्रकारकज्ञानं जातम् इति यदि कश्चित् ब्रवीति तदानीं रजतत्वज्ञानं विना कथं सम्भवति। श्रोतुः रजतत्वप्रकारकज्ञानविषयकज्ञानं रजतत्वज्ञानसापेक्षं वर्तते। अतः ब्रह्मदृष्टिरूपाणि ब्रह्मज्ञान अपेक्षाणि। तर्हि ब्रह्मज्ञान उद्गीथ उपासनं ब्रह्मज्ञान अपेक्षा। ब्रह्मज्ञान अपेक्षमिति कृत्वा अत्रैव चिन्तनीयानि, ब्रह्मविचारे एव चिन्तनीयानि उद्गीथ उपासनानि। यदा ब्रह्मज्ञानसापेक्षत्वात् यज्ञानसापेक्षं यत् तत् तद्विचारान्तर्गतमेव वर्तते। यज्ञानसापेक्षं ब्रह्मज्ञानसापेक्षम् उद्गीथ उपासनं तत् उद्गीथोपासनं ब्रह्मविचारे एव अन्तर्गतं वर्तते। अतः न संगतमिति भवता न वक्तव्यम्। तदेव वदति तान्यपि कर्माणि ज्योतिष्ठोमादि कर्माणि यत्र उद्गीथ उपासनम् अंगं भवति तान्यपि कर्माणि अनभिसंहितफलानि ब्रह्मविद्योत्पादकानि इति। अनभिसंहितफलानि तानि अनभिसंहितफलानि भवन्ति, ब्रह्मविद्या उत्पादकानि भवन्ति। ब्रह्मविद्योत्पादकानि इति तत् साद्गुण्य आपादकानि एतानि सुतरां एव संगतानि। ज्योतिष्ठोम यागे उद्गीथ उपासनम् उक्तम्। यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति इत्यस्ति। उद्गीथ उपासनेन सह ज्योतिष्ठोमयागः यदि क्रियते तदानीं सः यागः वीर्यवत्तरः भवति। वीर्यवत्तरत्वं नाम किं? प्रतिबन्धरहितत्वम्। वीर्यवत्तरत्वं नाम प्रतिबन्धरहितत्वम्। पृथग्य प्रतिबन्धफलमिति सूत्रकारः वीर्यवत्तरत्वस्य स्वयमेव व्याख्यानं कृतवान्। पृथक् हि अप्रतिबन्धफलम्। अप्रतिबन्धः इति वीर्यवत्तरत्व शब्दार्थः उक्तः। तदेव अत्र उच्यते ज्योतिष्ठोमादि यागाः उद्गीथ उपासन अंगकाः भवन्ति, परन्तु तेव यागाः अनभिसंहितफलाः यदि भवन्ति तदानीं ब्रह्मविद्योत्पादकाः भवन्ति। ब्रह्मविद्योत्पादकाः भवन्ति चेत् ब्रह्मविद्या साद्गुण्यम् आपादयन्ति किल। तत्साद्गुण्य आपादकानि इति सुतरां ह्यैव संगतानि।
तत्र सुतराम् अत्रैव तेषां सङ्गतिः वर्तते। तेषाञ्च कर्मस्वरूप अधिगमापेक्षा सर्वसम्मता तेषां नाम तेषां कर्मस्वरूप अधिगमापेक्षा उद्गीताद्युपासनानां कर्मस्वरूपापेक्षा उद्गीताद्युपासनानि सन्ति किल उद्गीताद्युपासनानि कर्मस्वरूपापेक्षाणि वा चेत् उद्गीताद्युपासनानि कर्मस्वरूपापेक्षाणि इत्यत्र सर्वेषां सम्मतिः वर्तते। यतः द्युदुष्टमयागः न ज्ञायते चेत् उद्गीत उपासनं कथम् अस्माभिः ज्ञातुं शक्यते? तदङ्गत्वेन किल तद् ज्ञातव्यम्। उद्गीताद्युपासनं कर्मस्वरूपापेक्षम् इति तु सर्वसम्मतम्। यतः उद्गीतोपासनम् उद्गीतः कर्मणा अङ्गम् तत्सम्बन्धी इदम् उपासनं कर्मस्वरूपस्य ज्ञानं यदि न भवति कर्मस्वरूपस्य यदि ज्ञानं न भवति तर्हि उद्गीत उपासनस्य ज्ञानमपि न भवति इत्येव अर्थः। एवञ्च कर्मस्वरूपज्ञानं विना उद्गीत उपासनं न भवति। उद्गीत उपासनं तावत् ब्रह्मविद्यायां सङ्गतम् ब्रह्मत्वप्रकारक उपासनं भवति इति कृत्वा ब्रह्मत्वप्रकारक उपासनं कृत्वा ब्रह्मविद्यायाम् उद्गीत उपासनं सङ्गतम्। ब्रह्मविद्यायां सङ्गतं यत् उद्गीत उपासनं तच्च उपासनं कर्मस्वरूप अधिगम अपेक्षं वर्तते। एतावता किम् आयाति? कर्मब्रह्ममीमांसयोः ऐक्यशास्त्रीयं वर्तते। एतावत्पर्यन्तं किमुक्तं? पूर्वपक्षः खण्डितः। पूर्वपक्षे कश्चित् अन्ते सङ्ग्रहश्लोकः वर्तते। विरोधात् अप्रमाणत्वात् चित्तशुद्ध्युपयोजनात् ज्ञानमात्रस्य हेतुत्व श्रुतेः सामर्थ्यतोऽपि च समाजङ्गताम् अधिकर्मसमुच्चयः इत्यस्ति। तत्र विरोधात् अप्रमाणत्वात् विरोधः कः इति चेत् द्वैतवासनाजनकत्वं विरोधः कर्मणां द्वैतवासनाजनकत्वं स्वीक्रियते। कर्माणि अनित्यफलकानि ज्ञानं तु मोक्षफलकं नित्यफलकं तत्र उच्यते। इदानीं विरोधः नास्ति। अस्माभिः अनभिसंहितफलानि कर्माण्येव उच्यन्ते तान्यपि नित्यफलकान्येव। तानि द्वैतवासनाजनकानि न भवन्ति। एवञ्च विरोधः नास्ति। किञ्च द्वैतवासनाजनकत्वं दोषाय अपि न भवति। पृथगात्मानं प्रेरितारञ्च मत्वा इति पृथक्त्वज्ञानमेव मोक्षसाधनम् इति श्रुतिः वदति चेत् पृथक्त्वज्ञानस्यैव मोक्षसाधनत्वं श्रुतिः यदि वदति तर्हि कथं द्वैतवासनाजनकत्वं विरोधः इति वक्तुं शक्यते? अविरोधः अप्रमाणत्वात् इत्युक्तम्। तत्र कर्मणः मोक्षसाधनत्वं प्रमाणशून्यं प्रमाणसिद्धं नास्ति। अथवा कर्मणः वेदनसाधनत्वं प्रमाणशून्यम् अप्रामाणिकं कर्मणां विविधिषासाधनत्वमेव वर्तते इत्युक्तम्। तदपि न क्रियावानेष ब्रह्मविदां वरिष्ठः क्रियावान् एषः ब्रह्मविविधिषूणां वरिष्ठः इति नोक्तम् ब्रह्मविदां वरिष्ठः इति। अतः ब्रह्मवेदनसाधनत्वं सप्रमाणकम् विरोधाद् अप्रमाणत्वात् चित्तशुद्ध्युपयोजनात् इत्युक्तम्। तत्र विविधिषार्थं मनःशुद्धिः अपेक्षिता। तादृशमनःशुद्धौ क्रियाणाम् उपयोगः इति पूर्वपक्षी अवदत्। तत्र वदति अस्माभिस्तथा नोच्यते। वेदनोत्पत्तिहेतुभूता या मनोविशुद्धिः तत्र कर्माणि उपयुज्यन्ते इति अस्माकं सिद्धान्तः। अपि च विविधिषार्थं कर्माणि अनुष्ठीयानि इत्युक्तावपि
अहरहः विमृशायाः निष्पत्त्यर्थम् अहरह अनुष्ठानं तु अपेक्षितमेव क्रियायाः त्यागः कर्तुम् अशक्यः इति क्रियायाः त्यागः कर्तुं ज्ञानमात्रस्य हेतुत्वश्रुतेः ज्ञानमात्रस्य हेतुत्वश्रुतिः तमेव विदित्वा अतिमृत्युमेति इत्यस्ति चेत् अस्माकम् इष्टावृत्तिः वयमपि ज्ञानादेव मोक्षः इति वदामः तत्र ज्ञानमात्रस्य हेतुत्वश्रुतेः सामर्थ्यतः सामर्थ्यतोऽपि वा सामर्थ्यं किम् चेत् मिथ्याभूतस्य बन्धस्य निवृत्तिः ज्ञानेनैव भवति कर्मणा न भवति इति कश्चित् दोषः उक्तः मिथ्याभूतस्य बन्धस्य निवृत्तिः ज्ञानैकसाध्या तत्र अन्यस्य कर्मणः प्रवेशः नास्ति इत्युक्तम् मिथ्याभूतस्य बन्धस्य निवृत्तिः ज्ञानेनैव भवति इति वस्तुसामर्थ्यम् इत्युक्तम् तत्र वदति प्रपञ्चस्य मिथ्यात्वम् अस्माभिः दूषितमेव प्रपञ्चस्य मिथ्यात्वं नास्ति एव न दूषितम् अस्माभिः प्रपञ्चस्य मिथ्यात्वम् अग्रे खण्ड्यते महापूर्वसिद्धान्ते प्रपञ्चस्य मिथ्यात्वं खण्ड्यते समाद्यङ्गकतां नानात् नदीकर्म समुच्चयः इति समाधि अङ्गकतां नानात् समाधीनामेव अन्तरङ्गोपायतां श्रुतिरेव इत्युक्तं किल अतः धीकर्मसमुच्चयः नास्ति इत्युक्तं तत्र वदति समाधीनामेव अङ्गत्वं कर्मणाम् अङ्गत्वं नास्ति इति भवता उक्तं तत्र कश्चित् विचारः समाधयः तावत् निवृत्तिरूपः कर्माणि तावत् प्रवृत्तिरूपाणि उभयोः कथम् एकत्र अङ्गत्वं भवितुम् अर्हति इति तत्र समाधानम् उच्यते सत्यं समाधिः निवृत्तिरूपः समाधिः निवृत्तिरूपः इत्यत्र अस्माकं न अनुपत्तिः परन्तु समाधीनां निवृत्तिरूपत्वेपि कर्मभिः न विरोधः कुतः इन्द्रियव्यापार उपरतिः समाधिः इन्द्रियव्यापाररूपः कर्मविशेषः इति किल भवता उक्तम् तत्र उच्यते अनभिसंहितफलानि कर्माणि भवन्ति किल तैः समाधीनां विरोधः नास्ति कुतः इति चेत् मोक्षार्थं क्रियमाणानि यानि कर्माणि तानि निवर्तकान्येव प्रवर्तकानि न भवन्ति इति अभिप्रायः समाद्यङ्गकतां नानात् अधिकर्म समुच्चयः अनन्तरं किम् उक्तमस्ति श्रवणादिक्रमोन्निद्र वाक्यजाधीर् निवर्तिका इत्युक्तम् श्रवणादिक्रमेण उन्निद्रं यत् वाक्यं श्रवणादिक्रमोन्निद्रम् इति वाक्यं तेन वाक्येन जन्यायाधीः वाक्यार्थज्ञानरूपा सा निवर्तिका इति तद् अस्माभिः खण्डितं शास्त्रादिभिः शास्त्रेण किं ज्ञातं शास्त्रेण तावत् उपासनस्यैव मोक्षसाधनत्वम् उक्तमिति कृत्वा श्रवणादिक्रमोन्निद्र वाक्यजाधीर्विमोचिका इति पक्षः तत्र खण्डितः इति तत्र विरोधात् अप्रमाणत्वादिति श्लोकद्वयस्य खण्डनं कृतमस्ति यदप्याहुः इति महापूर्वपक्षः अशेषविशेषप्रत्यनेकं चिन्मात्रं ब्रह्मैव परमार्थः अशेषविशेषप्रत्यनेकं तत्र बहवः विशेषाः सजातीय विजातीय स्वगत भेदाः विशेषशब्देन उच्यन्ते तत्प्रत्यनेकं चिन्मात्रं तत्प्रत्यनेकत्वपदार्थः मात्रशब्देन उक्तः अशेषविशेषप्रत्यनेक चिन्मात्रम् इत्यस्ति किल चिन्मात्रम् इत्येव अलम् मात्रशब्दस्यैव विवरणम् अशेषविशेषप्रत्यनेक इति
ब्रह्मैव परमार्थः इति चिन्मात्रं ब्रह्मैव परमार्थः इत्यस्ति तत्र कुतः एवकारः तत्र ब्रह्मैव इत्यनेन एवकारेण इव ब्रह्मैव इति एवकारेण सगुणब्रह्मव्यावृत्तिः कृता सगुणब्रह्मव्यावृत्तिः कृता स्वगतभेदव्यावृत्तिः कृता चिन्मात्रम् इत्यनेन अन्यत् भेदद्वयं व्यावर्तितम् तदतिरेकि नानाविध ज्ञातृ ज्ञेय तत्कृत ज्ञानभेदादि सर्वम् तत्रैव परिकल्पित तस्मिन्नेव परिकल्पितं मिथ्याभूतम् तदतिरेकि इदं ब्रह्म व्यतिरिक्ततया नानाविध ज्ञातृ ज्ञेय तत्कृत ज्ञानभेदादि तत्र ज्ञातृभेदः ज्ञेयभेदः तत्कृत ज्ञानभेदः ज्ञात्रवच्छिन्न ज्ञानभेदः ज्ञेयावच्छिन्न ज्ञानभेदः इति अत्र अयम् आशयः अद्वैतिनां पक्षे ज्ञानशब्देन ब्रह्मैव उच्यते वृत्तौ ज्ञानत्व उपचारः इत्युक्तम् वृत्तौ ज्ञानत्व उपचारः इत्युच्यते किल वृत्तिरपि तत्र कश्चित् अविद्यापरिणामः तत्कृतज्ञानभेदादि नाम तत्कृतज्ञानभेदादि नाम वृत्तिभेदः कथम् उच्यते वृत्तिस्तावत् तार्किकादिभिः उच्यमानज्ञानविशेषः एव तत्स्थाने वृत्तिः इति शब्दः तैः उच्यते तत्कृतभेदः ज्ञेयावच्छिन्नज्ञानभेदः ज्ञात्रवच्छिन्नज्ञानभेदः आदिशब्देन अवान्तरभेदाः विवक्षिताः अथवा आदिशब्देन तत्प्रयुक्तानि कार्याणि विवक्षितानि एवं भेदाः सन्ति एवं भेदैः किं भवति एतादृशभेदाः अतात्विकाः भेदाः भवन्ति एतैः भेदैः किं भवति एतैः भेदैः संसारः भवति तत्सर्वं तस्मिन्नेव परिकल्पितं ब्रह्मणि परिकल्पितं मिथ्याभूतं सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति सूत्रम् इति श्रुतिः सदैव सौम्ये इदम् अग्र आसीत् एकमेव अद्वितीयम् इति अत्र सदैव इत्यनेन एवकारेण विजातीयभेदः व्यावर्त्यते एकशब्देन सजातीयभेदः व्यावर्त्यते अद्वितीयम् इत्यनेन स्वगतभेदः व्यावर्त्यते इति श्रुतप्रकाशिका इदं श्रुतिवाक्यं पूर्वमेव आगतं तत्र केन पदेन किं व्यावर्त्यते इति अनन्तरं वदामि इति मया उक्तं कुतः उक्तमिति चेत् अत्र किञ्चित् विचारणीयं वर्तते श्रुतप्रकाशिकानुसारेण अतः मया अनन्तरम् उच्यते इत्युक्तम् अत्र श्रुतप्रकाशिकायाम् एवम् उक्तमस्ति सदैव इत्यनेन विजातीयभेदः एकमित्यनेन सजातीयभेदः अद्वितीयम् इत्यनेन स्वगतभेदश्च व्यावर्तिताः इति श्रुतप्रकाशिका तत्र तेषां कश्चित् श्लोकः वर्तते वृक्षस्य स्वगतो भेदः पत्रपुष्पफलादितः वृक्षान्तरात् सजातीयः विजातीयशिलादितः सदसद्वस्तुनोर्भेदत्रयं प्राप्तं निषिध्यते ऐक्य अवधारण द्वैतप्रतिषेधैः त्रिभिः क्रमात् इति पश्यन्तु प्राचीनम् इदं पद्यं तेषाम् ऐक्यम् अवधारणं द्वैतप्रतिषेधः ऐक्येन नाम एक शब्देन अवधारणवाचकेन एवकारेण द्वैतप्रतिषेधेन त्रिभिः किं क्रियते इति चेत् स्वगतभेदः सजातीयभेदः विजातीयभेदश्च क्रमेण व्यावर्त्यन्ते इत्युक्तम् तर्हि सदैव इति अवधारणे सदैव इति ऐक्य अवधारण इत्यस्ति किल
तत्र एकशब्देन स्वगतभेदः व्यावर्तितः, एवकारेण सजातीयभेदः व्यावर्तितः, विजातीयभेदः अद्वितीयशब्देन व्यावर्तितः इति अनेन श्लोकेन लभ्यते। श्रुतप्रकाशिकायां किम् उक्तमस्ति? तत्र अद्वितीयम् इत्यनेन स्वगतभेदः व्यावर्तितः इति अस्ति। एतस्मिन् श्लोके किम् अस्ति? अद्वितीयशब्देन विजातीयभेदः व्यावर्तितः इत्यस्ति। तर्हि तन्मत अनुसारः न कृतः टीकाकृद्भिः इति कश्चित् प्रश्नः भवितुमर्हति। तैः वृक्षस्य स्वगतो भेदः पत्रपुष्पफलादिकः इति श्लोकमात्रम् उक्त्वा एते निरस्यन्ते इति यद्युच्येत तर्हि कोऽपि दोषः नास्ति। तर्हि किम् उक्तं तैः? ऐक्यावधारणद्वैतप्रतिषेधैः त्रिभिः क्रमात्, ऐक्य अवधारणद्वैतप्रतिषेधैः त्रिभिः क्रमादिति क्रमादिति शब्दोऽपि प्रयुक्तः। यदि विरोधः भवति किल चेत् समाधानमुक्तं भावप्रकाशिकायां तथापि परव्यवहारदर्शनाद् अदोष इति द्रष्टव्यम्। एवमपि परेषां व्यवहारः अस्ति, अतः श्रुतप्रकाशिकाचार्यैः यद् अनुदितं तत्र दोषः नास्ति इति समाधानं। वस्तुतः अत्र निर्भरः कोऽपि नास्ति, एवमेव वक्तव्यमिति। प्रथमतः तत्र एकशब्देन स्वगतभेदः निरसनीयः, एकशब्देनैव स्वगतभेदः निरसनीयः, अद्वितीयशब्देन स्वगतभेदः न निरसनीयः इति किं श्रुतिवाक्यमस्ति वा? किमपि नास्ति। अतः महान् विवादः न कर्तव्यः इति अभिप्रायः। इदं वाक्यं प्रथमतः कुतः उक्तम् अद्वैतिभिः चेत् षड्विधतात्पर्य उपेतम् इदं वाक्यम्। अत एव भगवता वेदार्थसङ्ग्रहे छान्दोग्यस्य षष्ठप्रपाठकमेव व्याख्यातम्। छान्दोग्यस्य षष्ठप्रपाठके इदं वाक्यम् अस्ति, तत्र व्याख्यानं कृतं भगवता। कुतः व्याख्यानं? यत्र तु तत्र विवादः अस्ति तत्रैव व्याख्यानं कृतमस्ति। प्रकृतमनुसरामः। षड्विधतात्पर्य उपेतत्वम् अत्रापि अस्ति, मुण्डकेऽपि अस्ति, मुण्डकेऽपि अस्ति इति ते वदन्ति। परन्तु श्रुतप्रकाशकायां किम् उक्तं? षड्विधतात्पर्यलिङ्गोपेत सद्विद्यागतत्वात् इत्यस्ति। षड्विधतात्पर्यलिङ्ग उपेत सद्विद्यामात्रगतत्वात् इति नोक्तम्। अत्रापि अस्ति। अत्र तु अयं विशेषः, षड्विधतात्पर्य उपेतत्वम् अस्ति, षड्विधतात्पर्यलिङ्ग उपेतत्वम् अस्ति। षड्विधतात्पर्यलिङ्गानि कानि भवद्भिः ज्ञायन्ते किल? उपक्रमोपसंहारो अभ्यासः अपूर्वता फलम् अर्थवादो वक्ति च लिङ्गं तात्पर्यनिर्णये। अत्र षड्विधानि तात्पर्यलिङ्गानि भवन्ति कथं चेत् उपक्रम उपसंहारो। उपक्रमे सदैव सौम्यनवग्रासि एकमेव द्वितीयम् इति अद्वैतम् उक्तम्। तत्त्वमसि इति नवकृत्वः अभ्यासः कृतः। नवकृत्वः अभ्यासं विधाय तत्रापि ऐक्यमुक्तम्। उपक्रम उपसंहारम् अभ्यासः, तत्र अभ्यासः कृतः। तत्त्वमसि तत्त्वमसि इति अभ्यासः कृतः। अपूर्वता, अपूर्वता नाम तत्र आत्मैकत्वम् अस्ति किल? अद्वैतम्, अद्वैतं तावत् अभ्यास अपूर्वता। इदम् अपूर्वं वर्तते, अद्वैतम् अपूर्वं वर्तते। अपूर्वम् अद्वैतम् अत्र प्रतिपाद्यते इति उपक्रमोपसंहारौ अभ्यासः अपूर्वता। फलमपि अस्ति, यावन्नैवमोक्ष्ये अथ सम्पत्स्ये इति मोक्षः फलमित्युक्तम्। अर्थवादः उपपत्तिश्च अर्थवादोपपत्ति च इति अत्र अस्ति। अर्थवादः, बहु अर्थवादाः तु सन्ति। अत्र बहवः अर्थवाददृष्टान्ताः बहवः उक्ताः। तत्र एकैकत्रापि
कथाम् उक्त्वा पश्यतु एकम् उदाहरणं वदामि। जलमस्ति, जले लवणं संस्थाप्यते, लवणं दृश्यते, अनन्तरं न दृश्यते इत्यादिकं तत्र न्यग्रोधफलमाहार इत्यादिकं बहूनि तत्र उदाहरणानि उक्तानि, सर्वम् अर्थवादः। उपपत्तिः वर्तते अत्र, ऐक्ये उपपत्तिः वर्तते। इदम् ऐक्यम् उपपन्नं वर्तते, युक्तियुक्तं वर्तते। सर्वस्य जगतः मिथ्यात्वात् इदं भवितुमर्हति इति वदन्ति। मया किमर्थम् एतावता विस्तरेण अत्र विवरणं क्रियते इति चेत् इदमेव अस्माकं सिद्धान्तस्य अत्यन्तम् अपेक्षितम्। श्रुतिघट्टः इति उच्यते, स्मृतिघट्टः इति अनन्तरं भविष्यति। एतदुभयं भगवता अनन्तरं खण्ड्यते महासिद्धान्ते। अग्रे तावत् अन्ते खण्ड्यते। एकैकस्य वाक्यस्य स्वसिद्धान्तानुसारेण व्याख्यानं करिष्यते। तदानीम् एतेषां यो निर्णयः, सः निर्णयः दृढतया अस्माभिः ज्ञातव्यः। अन्यथा तु तत्र भाष्यकारैः यद् वक्ष्यते तस्य श्रवणमात्रेण कोऽपि लाभः न भवति। अनन्तरं मुण्डकवाक्यं मया उक्तं किल, मुण्डकेपि षड्विधतात्पर्यलिङ्गोपभेदत्वमस्ति। अथ परा विद्या, यया विद्यया तदक्षरम् अधिगम्यते, अक्षरशब्दवाच्यं ब्रह्म प्राप्यते, यत्तद् अद्रेश्यम् अग्राह्यम् अगोत्रम् अवर्णम् अचक्षुश्रोत्रम् तदपाणिपादं नित्यं विभुं सर्वगतं सुसूक्ष्मम् तदव्ययं यद्भूतयोनिं परिपश्यन्ति धीराः इत्यस्ति। तत्र श्रुत्यर्थः एवं वर्तते, अद्रेश्यं प्रत्यक्ष अगोचरम्, अग्राह्यम् अनुमान अगोचरम्, अगोत्रम् नामरहितम्, अवर्णम् नैल्यादिवर्णरहितम्, अचक्षुश्रोत्रम् अपाणिपादम् ज्ञानेन्द्रिय कर्मेन्द्रियरहितम्, नित्यं विभुम्। तत्र अचक्षुश्रोत्रं तदपाणिपादम् इत्यनेन उपलक्षणतया कानिचित् इन्द्रियाणि उक्तानि, आहत्य कोऽर्थः, ज्ञानेन्द्रियाण्यपि न सन्ति, कर्मेन्द्रियाण्यपि न सन्ति, उभयमपि नास्ति इत्यर्थः। तदपाणिपादम् नित्यं कालदेशाभ्याम् अपरिच्छिन्नम्, नित्यं विभुम्, नित्यं कालेन अपरिच्छिन्नम्, विभुम् देशेन अपरिच्छिन्नम्, सर्वगतं नाम सर्वेण जगता अधिष्ठानतया आश्रितम्, सर्वजगत्प्रकारक विवर्ताधिष्ठानत्वम्, सर्वजगत्प्रकारक भ्रमविशेष्यत्वम् इत्यर्थः सर्वगतत्वम् इत्यस्य। सुसूक्ष्मम् तत्र तदेव वस्तुपरिच्छेदरहितम् इत्युच्यते अद्वैतिभिः। अद्वैतिनां सिद्धान्ते वस्तुपरिच्छेदरहितत्वं नाम सर्वप्रकारकभ्रमविशेष्यत्वम्। सम्यक् ज्ञातव्यं वस्तुपरिच्छेदत्वम् इति। वयमपि वस्तुपरिच्छेदत्वं ब्रह्मणः स्वीकुर्मः, अद्वैतिनोपि स्वीकुर्वन्ति। अद्वैतिनः वस्तुपरिच्छेदरहितत्वम् इत्यस्य व्याख्यानं कुर्वन्ति, ब्रह्मव्यतिरिक्तं द्वितीयं वस्तु नास्ति इति। इत्येव सर्वत्र लिख्यते। वस्तुतः तद् वस्तुपरिच्छेदरहितत्वं नास्ति, ब्रह्मव्यतिरिक्तं द्वितीयं वस्तु नास्ति इति ते न वदेयुः किल। ब्रह्मव्यतिरिक्तं द्वितीयं वस्तु नास्ति इत्युक्तौ ब्रह्मव्यतिरिक्तं सिद्धं वा न वा इति प्रश्नः क्रियेत। ब्रह्मव्यतिरिक्तं किञ्चित् वस्तु सिद्धं वा न वा इति। अतः सर्वप्रकारक भ्रमविशेष्यत्वम्। इदानीं प्रश्नः क्रियते, सर्वपदार्थः प्रसिद्धो वा? सर्वप्रकारक भ्रमविशेष्यत्वम् इति सर्वप्रकार भ्रमस्तु प्रसिद्धः, सर्वत्वेन रूपेण भ्रमस्तु प्रसिद्धः। सर्वं वस्तु प्रसिद्धं मास्तु, सर्वप्रकारक भ्रमस्तु प्रसिद्धः किल इति ते वदन्ति। सुसूक्ष्मं नाम अदृश्यत्वम्,
यद्भूतयोनिं तदव्ययं यद्भूतयोनिं परिपश्यन्ति धीराः धीराः नाम मुक्ताः भूतयोनिं भूतानां योनिं जगत्कारणभूतं परिपश्यन्ति तदव्ययं व्ययरहितं नाशरहितम् इत्यर्थः। सत्यं ज्ञानमनन्तं ब्रह्म अमृत जड़ परिच्छेदरहितं निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनं निष्कलं कलारहितं निरवयवं निष्क्रियं नाम क्रियारहितं यतः क्रियारहितं अतएव निरवयवं क्रियावत् भवति चेत् अवयवाः भवन्त्येव शान्तं ऊर्मिषट्करहितं अशनाया विपासे शोकमोहो जरामृत्यु इति ऊर्मयः निरवध्यं निरञ्जनं निरवध्यं नाम कर्मसम्बन्धरहितं निरञ्जनं तत्फलरहितं कर्मसम्बन्धेन यत् फलं भवति तत्फलमत्र न भवति यस्यामतं तस्य मतं मतं यस्य न वेद सः अविज्ञातं विजानतां विज्ञातं अविजानतां यस्य अमतं तस्य मतं यस्य न ज्ञातं यस्य मननस्य विषयो नास्ति तस्य मननस्य विषयः यस्य अविज्ञातं यस्य विज्ञानशब्देन ध्यानम् उच्यते यस्य ध्यानस्य विषयो नास्ति तस्य तेन सह ध्यातो वर्तते तेन किम् उच्यते अत्र तेन किम् उच्यते सः ध्यानविषयो न सः मननविषयो न तर्हि सः ज्ञानविषयो न इति आगच्छति ज्ञानविषयो न इति कुतः उच्यते निर्गुणत्वार्थम् उच्यते सः ज्ञानविषयत्वम् इति गुणः तस्य भविष्यति न दृष्टेर्द्रष्टारं पश्येः न मतेर्मन्तारं मन्वीथाः न दृष्टेः द्रष्टारं पश्येः दृष्टेः अत्र अस्माकं रीत्या अत्र तार्किकमतखण्डनं क्रियते इति तेषां मतरीत्या न दृष्टेर्द्रष्टारं पश्येः इत्यत्र न दृष्टेः द्रष्टारं दृष्टेः नाम ज्ञानस्य द्रष्टा यः भवति ज्ञाता तं न पश्येः नाम सः ज्ञाता न भवति सः ज्ञाता न भवति चैतन्यस्वरूपः तत्र ज्ञातृत्वं नास्ति इति तत्र उपनिषद्भाष्यकारैः तत्र व्याख्यानं कृतमस्ति अन्तःकरणवृत्तेः तत्र अन्तःकरणवृत्तेः द्रष्टारं स्वरूपभूतचैतन्येन व्याप्तारं तस्याः अपि भासकम् अन्तःकरणवृत्त्या न पश्येः इति व्याख्यानं तैः कृतमस्ति प्रत्यगात्मा नाम चैतन्यम् अन्तःकरणवृत्त्या न द्रष्टव्यम् इति व्याख्यानम् अद्वैतिभिः कृतम् परन्तु न दृष्टेर्द्रष्टारं पश्येः इत्यस्य व्याख्यानं दृष्टृत्वेन न पश्येः इति यत्कृतं श्रुतप्रकाशिकायां तद्विरुद्धमेव भाति तैः तथा न कृतं किल इत्येतत् तत्र वदति तत् तेषाम् अनिष्टं न भवति इति मन्तव्यम् इति आनन्दो ब्रह्म इति आनन्दस्वरूपं ब्रह्म आनन्दी नास्ति आनन्दवान् नास्ति आनन्दस्वरूपं ब्रह्म निर्गुणम् इदं सर्वं यत् अयमात्मा यद्यत् वर्तते लोके तत्सर्वम् आत्मा नाम सर्वप्रकारकभ्रमविशेष्यः आत्मा सर्वम् आत्मैव आत्मापेक्षया अन्यद्वस्तु नास्ति आत्मैव सर्वात्मना भासते नेह नानास्ति किञ्चन मृत्योस्तु मृत्युमाप्नोति यैह नानेव पश्यति यः इह नानेव पश्यति नाना इव भिन्नत्वेन पश्यति नाना पदार्थाः सन्ति अतः नाना शब्दस्य भेदः इति एकः अर्थः नाना शब्दस्य भिन्नः इत्यपि अर्थः वर्तते पक्षद्वयमपि अद्वैतिभिः स्वीकृतमस्ति नाना एह नेह नानास्ति किञ्चन इत्युक्ते एकादश अर्थाः वा सुरपुरं स्वामिभिः लिखिताः वर्तन्ते ब्रह्मगुणदर्पणे हरिगुणदर्पणे बहवः अर्थाः उक्ताः सन्ति अस्माकं तत्र अद्वैतिनां रीतिम् अनुसरामः इह ब्रह्मणि यः नाना भेदं पश्यति सः नाना पश्यति
इह ब्रह्मणि यः नान्येव भेदमिव पश्यति। वस्तुतः भेदः नास्ति। अस्माकम् आचार्यैः उच्यते इवेति अलीके इति। वस्तुतः भेदः नास्ति एव। अतः श्रुति वदति नानेव पश्यति सः मृत्योः सः मृत्युमाप्नोति। मृत्योः संसारात् संसारं प्रति गच्छति। तत्र भेददर्शनेन संस्कारः अनेन प्राप्तः। पुनः भेदमेव पश्यति चेत् पुनः संसारः एव भवति। यत्र हि द्वैतमिव भवति, अत्रापि इव इति अलीके, यत्र द्वैतमिव भवति, वस्तुतः द्वैतं नास्ति, भवति भवति नाम अनुभवति इत्यर्थः। तदानीम् इतरः इतरं पश्यति, तदा इतरः द्वितीयः इतरं पश्यति, अन्यं पश्यति। यत्र तु अस्य आत्मैव अभूत्, यदा तु तस्य आत्मैव अभूत्, आत्मा मात्रम् अभूत् नाम अनुभवविषयः भवति, तदा कः केन कं पश्येत्, कः इति अध्याहार्यम्। यत्र पूर्वं तु पश्यति इत्यत्र कः इत्यस्ति किल। यत्र हि द्वैतमिव भवति, भवति नाम अनुभवति इत्यर्थः। भवति तदा इतरः इतरम् इतरेण पश्यति। द्वैतं वर्तते चेत् सर्वं भवति। किञ्चित् उपकरणं भवति, किञ्चित् कर्म भवति, द्रष्टा कश्चित् भवति। यदा सर्वम् आत्मैव अभूत्, आत्मैव यदा ज्ञातं वर्तते तदा कर्ता कुत्र अस्ति, कर्म कुत्र अस्ति, करणं कुत्र अस्ति। वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यं। यद् एकैकमपि श्रुतिवाक्यम् अर्थेन साकं कण्ठस्थीकृत्य स्थापनीयम्। वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यं। वाचारम्भणं, वाचारम्भणं नाम वागालम्बनम् इत्यर्थः। वागालम्बनं व्यावहारिकं। विकारो नामधेयं, घटादिः विकारः। नामधेयं नाम घटः पटः इति नामधेयं सर्वं मृत्तिकेत्येव सत्यम्। उपादानमेव सत्यम्। मृत्तिकेत्येव सत्यम्, मृत्तिकेत्येव सत्यम्, मृत्तिकेत्येव प्रामाणिकम्। अन्यत् सर्वम् अप्रामाणिकम्। अनेन किम् उच्यते, ब्रह्मोपादानकं जगत् ब्रह्मैव सत्यम्, अन्यत् सर्वं मिथ्या। यदा हि एव एष एतस्मिन् उदरमन्तरं कुरुते अथ तस्य भयं भवति। यदा हि एव एषः जनः उपासकः एतस्मिन् ब्रह्मणि अवधारणे दरं स्वल्पम् अन्तरं कुरुते, भेदं जानाति, अन्तरं भेदं कुरुते नाम जानाति, अथ तस्य भयं भवति, संसारो भवति। न स्थाने एतत् सर्वं श्रुतिवाक्यम् अत्र उपात्तमस्ति। अनन्तरं स्मृतिवाक्यं। तत्र प्रथमतः सूत्राणि। न स्थानतोऽपि परस्य उभयलिङ्गं सर्वत्र हि। न स्थानतोऽपि परस्य उभयलिङ्गं सर्वत्र हि। स्थानतोऽपि स्थानेनापि परस्य साकारत्वं वा निराकारत्वं वा न भवति। अद्वैतिनां ग्रन्थे एवमेव उक्तमस्ति, उभयलिङ्गम् उभयाकारत्वं साकारत्वं वा निराकारत्वं वा ब्रह्मणि न भवति। सर्वत्र स्थितस्यापि ब्रह्मणः साकारत्वमपि नास्ति, निराकारत्वमपि नास्ति। यतः कुतः तद्ब्रह्म निर्विशेषं वर्तते इति व्याख्यानं तैः क्रियते। परन्तु श्रुतप्रकाशिकायाम् एवं कृतमस्ति, उभयलिङ्गम् इत्यनेन साकारत्वं साकारनिराकारत्वं च सर्वत्र स्थितस्यापि ब्रह्मणः सर्वत्र स्थानतोऽपि सर्वत्र स्थितस्यापि ब्रह्मणः उभयलिङ्गं न
साकारत्वं साकार निराकारत्वं च नास्ति इति। अनेन किं भवति निर्गुणत्वं ब्रह्मणः उक्तम् इति श्रुतप्रकाशिका व्याख्या। भावप्रकाशिकायां किञ्चित् विचारितं तेषां ग्रन्थे साकारत्वं निराकारत्वं च किल खण्डितं, तर्हि साकार निराकारत्वम् इति कुतः तैः उक्तम् इति चेत् तत्र तथापि पाठः भवितुमर्हति इति भावप्रकाशिकाकारः वदन्ति। साकारत्वं निराकारत्वं च इति पाठः श्रुतप्रकाशिकायां कर्तुं शक्यते इति। अस्तु, मायामात्रं तु कात्स्नेन अनभिव्यक्तस्वरूपत्वात् स्वप्नविषये इदं सूत्रं स्वाप्नपदार्थः सर्वोऽपि मायामात्रं मायिकं मिथ्याभूतं कात्स्नेन अनभिव्यक्तस्वरूपत्वात् तत्र जीवः कात्स्नेन अनभिव्यक्तस्वरूपः जीवः सर्वात्मनः तत्र जीवः तत्र सृष्टुं न शक्नोति। अस्माकं रीत्या अर्थः एवं वर्तते, मायामात्रं तु इत्यस्य सर्वम् आश्चर्यरूपं भगवतः कार्यमिदं स्वाप्नपदार्थजातं। जीवस्तु कात्स्नेन अनभिव्यक्तस्वरूपः तदानीं यतः संसारदशायां वर्तमानः जीवः, अतः जीवः कर्ता न भवितुमर्हति स्वाप्नपदार्थस्य, भगवानेव कर्ता इति अस्माकं रीत्या व्याख्यानं। तेषां रीत्या व्याख्यानं तु किञ्चित् तेषां ग्रन्थः द्रष्टव्यः, परन्तु मायामात्रम् इत्यस्य मिथ्याभूतम् इत्यर्थः तेषाम् अभिमतः। तत्र तु विचारः कोऽपि न कर्तव्यः। इतः परं श्रीविष्णुपुराणश्लोकाः अत्र उदाह्रियन्ते, इदमेव मुख्यम्। श्रीविष्णुपुराणश्लोकाः परमप्रमाणभूताः शाङ्करमतेऽपि। प्रत्यस्तमिदभेदं यत् सत्तामात्रमगोचरं वचसा मातृसंवेद्यं तज्ज्ञानं ब्रह्मसंज्ञितम्। प्रत्यस्तमिदभेदं यत् सजातीय विजातीय भेदरहितं सत्तामात्रं स्वगतभेदरहितं अगोचरं वचसां वाङ्मनस अवेद्यं वाङ्मनस अवेद्यं भवति। वाचा मनस यतो वाचो निवर्तन्ते अप्राप्य मनसा सह वचसाम् अगोचरम् आत्मसंवेद्यं स्वप्रकाशं यद् ज्ञानं वर्तते तत् ब्रह्मसंज्ञितं। तत् ब्रह्मसंज्ञितं ब्रह्म इति संज्ञा मात्रं। वस्तुतः अत्र ब्रह्म इति संज्ञायाः सः अर्थः इत्यपि नास्ति, वाचकभावोऽपि नास्ति। ज्ञानस्वरूपम् अत्यन्तनिर्मलं परमार्थतः, ज्ञानस्वरूपम् अत्यन्तनिर्मलं परमार्थः तमेव अर्थस्वरूपेण भ्रान्तिदर्शनतः स्थितम्। तमेव अर्थस्वरूपेण वर्तमानं तु विद्यमानं तु ज्ञानस्वरूपमेव। जनाः किं चिन्तयन्ति, अयं घटः अयं पटः कुड्यं कुसूलं वृक्षः मठः इति अर्थस्वरूपेण भ्रान्तिदर्शनेन स्थितं पश्यन्ति। ज्ञानस्वरूपम् अत्यन्तनिर्मलं परमार्थतः तमेव अर्थस्वरूपेण भ्रान्तिदर्शनतः स्थितम्। परमार्थस्त्वमेवैकः नान्योऽस्ति जगतःपते। भूवराहं प्रति उच्यते, भवानेव जगतःपते, त्वमेव एकः परमार्थः, नान्यः कोऽपि नास्ति। एतद् दृश्यते मूर्तम् एतद् ज्ञानात्मनस्तव भ्रान्तिज्ञानेन पश्यन्ति जगद्रूपम् अयोगिनः इति। लोके यद्यत् मूर्तक्रियावद् भवति तत्सर्वं ज्ञानात्मनः तव ब्रह्मणः यद् मूर्तरूपं तत्सर्वं जगद्रूपं पश्यन्ति अयोगिनः। भ्रान्तिज्ञानेन अयोगिनः जगद्रूपं पश्यन्ति। सर्वं भगवतो मूर्तं, भगवदपेक्षया भिन्नं नास्ति। ज्ञानस्वरूपम् अखिलं जगदेतत् अबुद्धयः अर्थस्वरूपं पश्यन्तः भ्राम्यन्ते मोहसंप्लवे। ज्ञानस्वरूपं वस्तु अर्थरूपेण यदि पश्यन्ति तर्हि मोहसंप्लवे, मोहे मुग्धाः भविष्यन्ति।
ये तु ज्ञानविदः शुद्धचेतसः, ये ज्ञानविदः भवन्ति शुद्धचेतसः, ते अखिलं जगत् ज्ञानात्मकं प्रपश्यन्ति, ते अखिलं जगत् ज्ञानात्मकं प्रपश्यन्ति तद्रूपं परमेश्वर। तस्यात्मपरदेहेषु सतोपि, तस्य आत्मा निज परदेहेषु सतोपि एकमयं हि यत्, एकमयं न एकमेव यत् विज्ञानं परमार्थो हि द्वैतिनः अतथ्यदर्शिनः। विज्ञानं परमार्थः, द्वैतिनः यः भेदज्ञानवन्तः वर्तन्ते अतथ्यदर्शिनः, असत्यं पश्यन्ति। यद्यन्योऽस्ति परः कोऽपि मत्तः पार्थिवसत्तमः तदैषोऽहम् अयञ्चान्यः वक्तुमेव अपेक्ष्यते। यदि अन्यः अस्ति परः कोऽपि, एतद् श्रीविष्णुपुराणे अत्र जडभरतवृत्तान्ते वर्तते। जडभरतः इति कश्चित् भवद्भिः सर्वैः उपन्यासे श्रुतः स्यात्। कश्चित् जडभरतः इति तपस्वी, सः ब्रह्मज्ञानी आसीत्। राजा गतः, तत्र राजा तत्र गतवान्, राज्ञः शिबिकायाः धारणार्थं किञ्चित् क्लेशः आसीत्। तदानीं तत्र एते जनाः किं कृतवन्तः, भृत्याः, अयं कश्चित् दृढः वर्तते, तम् आह्वयामि इति आहूतवन्तः। अयं तु आहूतः स्वयं शिबिकां वहति स्म। तस्मिन् समये किं जातं, शिबिकावहने काचित् शैली वर्तते खलु, तां शैलीम् अजानानः अयम् अन्यथा शिबिकां गृहीतवान्। तस्मिन् समये तेषां कोपः जातः, तैः ताडितः। तदानीम् एतद् उपदेशं कृतवान्, ब्रह्मज्ञानी किल, सः एवं चिन्तितवान्, एतैः ताडितः अहम्, एवं ताडनेन पापं गच्छति, प्रारब्धपरं पापं तु किञ्चित् अवशिष्टमस्ति, तद् गच्छति इत्येव चिन्तितवान् इति। तदानीं तस्य उपदेशः एवं, यदि अन्यः परः मत्तः अस्ति, कोऽपि अस्ति पार्थिवसत्तमः, तदा एषः अहम् अयञ्च अन्यः इति वक्तुं शक्यते, तथा नास्ति। वेणुरन्ध्रविभेदेन भेदः षड्ज्यादिसंज्ञितः। वेणोः रन्ध्रविभेदेन भेदः भवति, षड्ज्यादि, तत्र षड्ज प्रभृतयः रागः भवन्ति, षड्ज प्रभृतयः स्वराः भवन्ति। एवं सप्त स्वराः भवन्ति, निषाद ऋषभ गान्धार षड्ज मध्यम दैवताः इति किल, एवं सप्तस्वराः। रागस्तावत् द्वासप्तति मेलकर्ता रागः इति उच्यन्ते। रागाः बहु संख्याकाः वर्तन्ते। तत्र वेणोः रन्ध्राणां विभेदेन षड्ज्यादिसंज्ञितः भेदः भवति। कथं भवति? अभेदेन व्यापी यः वायुः तस्यैव भिन्नभिन्नस्वराः भवन्ति, षड्ज्यादिभेदाः भवन्ति। तद्वत् एकस्य परमात्मनः एव एते पदार्थाः घटपटादयः इति। सोऽहं स च त्वं स च सर्वमेतत् आत्मस्वरूपं तज भेदमोहम् इति तस्तेन स राजवर्यः तत्याजभेदं परमार्थदृष्टिः। सोऽहं स च त्वं स च सर्वमेतत् आत्मस्वरूपं तज भेदमोहम् इति ईरितः तेन स राजवर्यः तत्याजभेदं परमार्थदृष्टिः। परमार्थदृष्टिस्तः स राजा भेदमोहं त्यक्तवान् इति। विभेदजनके अज्ञाने नाशम् आत्यन्तिके गते, विभेदजनके अज्ञाने अत्यन्तं नाशं प्रति गते सति आत्मनो ब्रह्मणो भेदम् असन्तं कः करिष्यति? आत्मनः ब्रह्मणश्च परस्परं भेदम् असन्तं कः करिष्यति, कः जानीयात्? एतावत्पर्यन्तं श्रीविष्णुपुराणश्लोकाः उक्ताः। एतेषां श्लोकानाम् अत्यन्तं संक्षिप्ततया अर्थवर्णनं मया कृतमस्ति। सिद्धान्ते तावत् स्वयं श्रुतप्रकाशिकाचार्यैः भावप्रकाशिकाचार्यैः अस्य घटस्य निरूपणपूर्वकं पुराणे अयं घटः कुत्र अस्ति, तत्र पूर्वापरप्रसङ्गः कः, यत् सर्वं निरूप्य श्लोकार्थः अस्मत्सिद्धान्तरीत्या निरूपितः वर्तते। अतः एते श्लोकाः कण्ठस्थाः न केवलं
अर्थेन साकं धार्यः अहमात्मा गुणाकेश सर्वभूताशयस्थितः गीतावाक्यम् अहमात्मा गुणाकेश गुडाकेशः नाम आलस्यरहितः इत्यर्थः आलस्यं जितवान् अर्जुनः सर्वभूताशयस्थितः अहम् क्षेत्रज्ञञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत सर्वेषु क्षेत्रेषु वर्तमानः क्षेत्रज्ञः अहमेव तर्हि किमस्ति अहमेव एकः अन्यः कोऽपि आत्मा नास्ति तदस्ति विना यत् स्यात् मया भूतं चराचरं मया तत्र विना भूतं चराचरं नास्ति न तदस्ति विना यत् स्यात् तत् नास्ति यत् मया तत् चराचरं भूतं नास्ति तत् चराचरं भूतं नास्ति यत् मया विना स्यात् इत्यादिभिः वस्तुस्वरूपोपदेशपरैः शास्त्रैः निर्विशेषचिन्मात्रं ब्रह्मैव सत्यम् अन्यत् सर्वं मिथ्या इत्यभिधानात् एकमेव पदं व्याख्यातव्यं वस्तुस्वरूपोपदेशपरैः एकेन पदेन बृहत्पदेन अद्वैतिभिः वेदान्तिनः सिद्धान्तः खण्डितः वस्तुस्वरूपोपदेशपरैः इत्यस्य कोऽर्थः एतानि वाक्यानि वस्तुस्वरूपप्रतिपादनपराण्येव एतानि वाक्यानि वस्तुस्वरूपोपदेशपराण्येव किमर्थम् एवम् उक्तम् इति चेत् अस्माकं सिद्धान्ते वयं किं वदामः पृथगात्मानं प्रेरितारञ्च मत्वा भोक्ता भोग्यं प्रेरितारञ्च मत्वा बहूनि वाक्यानि सन्ति भेदप्रतिपादकानि इति वदामः परन्तु किं भवति अत्र बहूनि वाक्यानि भवद्भिः प्रतिपाद्यन्ते तानि सर्वाण्यपि उपासनप्रतिपादनपराणि वस्तुस्वरूपोपदेशपराणि न भवतु तेन किम् उपासनप्रतिपादनपराणि चेत् वस्तुसत्यत्वं विनापि सम्पद्यते प्रतिपादकवाक्यानि सन्ति किल वस्तुसत्यत्वे न प्रमाणानि कश्चित् वर्तते भृत्यः तं राजत्वेन जानीहि इति कश्चित् वदति सः राजा न भवेत् नाम अतः उपासनपराणि वाक्यानि वस्तुस्वरूपपराणि न भवन्ति ज्ञायते वा अतएव वस्तुस्वरूपप्रतिपादन वस्तुस्वरूपोपदेशपरैः इति एकेन वाक्येन अद्वैतिभिः अस्माकं तत्र उदाहृतवाक्यानि सन्ति तानि सर्वाणि वाक्यानि समाहितानि पश्यन्तु यत्र यत्र भेदप्रतिपादनं वर्तते तत्र सर्वत्रापि ज्ञानं प्रतिपाद्यते मत्वा सर्वत्र पश्यतु पृथगात्मानं प्रेरितारञ्च मत्वा भोक्ता भोग्यं प्रेरितारञ्च मत्वा एवमपि अन्यत्र वक्तुं शक्यते एवञ्चेत् अस्माकं सिद्धान्तः कः भवितुमर्हति इति चेत् अनन्तरं वक्ष्यते अयं प्रश्नः भवद्भिः मनसि स्थापनीयः अस्तु एतावत्पर्यन्तं ब्रह्मैव सत्यम् इत्यत्र वाक्यानि उक्तानि श्रुतिस्मृत्यादीनि इतः परम् अन्यत् मिथ्या इत्यत्र प्रमाणानि वक्तव्यानि किल ततः प्राक् किं नाम मिथ्यात्वम् इति प्रतिपादयति मिथ्यात्वं नाम प्रतीयमानत्वपूर्वक यथा वस्तुज्ञाननिवर्त्यत्वम् मिथ्यात्वं नाम किं प्रतीयमानत्वपूर्वक यथा वस्तुज्ञाननिवर्त्यत्वम् प्रतीयमानत्वपूर्वक यथावस्थित वस्तुज्ञाननिवर्त्यत्वं मिथ्यात्वम् इति वदति पश्यतु रजतं मिथ्या प्रतीयते यथावस्थित वस्तुज्ञाने निवर्तते अतः रजतं मिथ्या
अत्र अद्वैतिनः पृच्छेयुः एतादृशपरिष्कारः अस्माकं ग्रन्थे नास्त्येव। पञ्चमिथ्यात्वपरिष्काराः तेषां ग्रन्थे सन्ति अद्वैतसिद्धौ उपात्ताः। एते मिथ्यात्वपरिष्काराः अद्वैतसिद्धिकाराणां न। एते मिथ्यात्वपरिष्काराः न्यायामृते उदाहृताः। न्यायामृते उदाहृताः मिथ्यात्वपरिष्काराः तेषामपि न। तत्पूर्वतनः अद्वैतिनः ये आसन् विवरणकारेण उक्तमेकम्, अन्येन उक्तमेकम्, तत्सर्वं सङ्गृह्य न्यायामृतकारेण पञ्चपरिष्काराः अनूद्य खण्डिताः। तत्र इदं तु नास्त्येव इति चेत् अत्र प्रतीयमानत्वपूर्वक यथावस्थितवस्तुज्ञाननिवर्त्यत्वम् इत्युच्यते किल। प्रतिपन्नोपाधौ त्रैकालिक निषेधप्रतियोगित्वम् इति एकं मिथ्यात्वलक्षणमस्ति किल, तस्यैव अयम् अनुवादः। प्रतिपन्न उपाधौ इति प्रतीयमानत्व इति। प्रतिपन्न इति तप्रत्ययः वर्तते, तदेव अत्र पूर्व इति। प्रतिपन्न इति तप्रत्ययः भूतार्थे किल, अत्र पूर्वशब्देन अनुवादः कृतः प्रतीयमानत्वपूर्वक। यथावस्थितवस्तुज्ञाननिवर्ति इत्यस्ति किल, त्रैकालिकनिषेधप्रतियोगित्वम् इति। निषेधशब्देन तैस्तु किम् उच्यते, ज्ञानमेव उच्यते। निषेधशब्देन नेह नास्ति न इति ज्ञानमेव उच्यते। त्रैकालिकनिषेधप्रतियोगित्वम् इति तदेव यथावस्थितवस्तुज्ञाननिवर्तित्वम् इत्युक्तमस्ति। यथा रज्ज्वाद्यधिष्ठानसत्त्वादेः दोषवशाद्धि तत्र तत्कल्पनम् एतावदस्ति किल। अत्र दलप्रयोजनं श्रुतप्रकाशिकायाम् अस्ति। इदं विना भाष्यपङ्क्तिः तु सेव्यते च समीचीनं न भवति। अद्वैतिभिः एवम् उच्यते, इदं जगत् अस्ति किल, जगत् सत्यं वा न वा इति पृष्टे इदं सत् इति वक्तुं न शक्यते। सत् चेत् न बाध्येत। अस्तु असत् तुच्छम्, असत् चेत् न प्रतीयेत। इदं च प्रतीयते बाध्यते च, अतः सः सद्भिन्नम् इति अद्वैतिभिः उच्यते। अत्र निवर्त्यत्वमात्रम् यदि उच्यते तर्हि मुद्गरनिवर्त्य घटादौ अतिव्याप्तिः, अतः ज्ञाननिवर्त्य इत्युक्तम्। ज्ञाननिवर्त्यत्वं पुनः अतिव्याप्तम्। तत्र ईश्वरसङ्कल्पः तस्य तु शक्तिविशेषः वर्तते। शक्तिमान् ईश्वरसङ्कल्पः। शक्तिमदीश्वरसङ्कल्पेन निवर्त्ये संकल्पस्तु ज्ञानविशेषः। शक्तिमद ईश्वरसङ्कल्परूपज्ञाननिवर्त्ये वस्तुनि अतिव्याप्तिः। ज्ञाननिवर्त्यत्वं तत्र अस्ति। इदानीं भगवता किं भवति, सूर्यरश्मिः निवर्तिता भगवता कृष्णेन सुदर्शनद्वारा इति उच्यते। वस्तुतः सुदर्शनद्वारा न निवृत्तिः कृता, सर्वं भगवत्सङ्कल्पविशेषः एव। भगवत्सङ्कल्पविशेषेण अस्माभिः तथा चिन्त्यते। भगवत्सङ्कल्पविशेषेण सर्वं रुद्धं भवति। सङ्कल्पविशेषेण निवर्त्ये वस्तुनि अतिव्याप्तिर्भवति। अथवा अन्यद् उदाहरणं गृह्यताम्। भगवत्सङ्कल्पविशेषेण तत्र निवर्त्यं बहु वस्तु वर्तते। अतः किं वक्तव्यमिति चेत् यथावस्थितज्ञाननिवर्त्यत्वम् इत्युक्तम्। यथावस्थितवस्तुज्ञाननिवर्त्यत्वम् इति तत्र भगवत्सङ्कल्पः यथावस्थितवस्तुज्ञानं नास्ति, तत् यथार्थज्ञानं नास्ति। सङ्कल्पविशेषेण निवृत्तिः तत् जाता। सङ्कल्पविशेषः यद्यपि ज्ञानमेव तच्च यथार्थमेव, यथार्थज्ञानत्वेन आकारेण निवृत्तिर्नास्ति।
यथार्थज्ञानत्वावच्छिन्न निवर्तकता निरूपित निवर्त्यत्वं तत्र नास्ति। शक्त्यवच्छिन्न निवर्तकता निरूपित निवर्त्यत्वम् अस्ति इति। यथावस्थित वस्तुज्ञान निवर्त्यत्वम् इति कुतः उच्यते? यथावस्थित ज्ञान निवर्त्यत्वम् इत्युक्तौ तत्र भ्रान्तिरपि यथावस्थित ज्ञानमेव। यथावस्थिता भ्रान्तिः, यथावस्थितं च तत् ज्ञानं च इत्युक्तौ विषयस्य अयथावस्थितत्वेपि ज्ञानस्य यथावस्थितत्वम् अस्ति इति कृत्वा पुनः दोषः स्यात्। अतः यथावस्थितं यत् वस्तु तद्विषयकज्ञानं च लाभार्थं वस्तुशब्दः तत्र प्रयुक्तः। अस्तु, यथावस्थितवस्तुज्ञान निवर्तित्वं प्रयुक्तो ज्ञानप्रागभावे अतिव्याप्तिः, अतः प्रतीयमानत्वपूर्वक इत्युक्तम्। ज्ञानप्रागभावस्तु प्रतीयमानः सन् न निवर्त्यते। तत्र वदति कदाचित् ज्ञानप्रागभावोऽपि प्रतीयमानः सन् निवर्त्यते। प्रतीयमानः सन् निवर्त्यते कुत्र इत्युक्ते अहम् इदानीम् अज्ञानी अस्मि, आचार्यस्य सकाशे मया अयं प्रश्नः करिष्यते, आचार्यस्तु अस्य समाधानं वक्ष्यति, समाधानं तेन उच्यते चेत् मम ज्ञानं गमिष्यति, मम अज्ञानं गमिष्यति, ज्ञानप्रागभावो गमिष्यति। एवञ्च ज्ञानप्रागभाव गमनं प्रतीयमानपूर्वकत्वं, ज्ञानप्रागभावस्तु प्रतीयमानः, प्रतीयमानः सन् ज्ञानप्रागभावः निवर्तते। प्रतीयमानत्वपूर्वक यथावस्थितवस्तुज्ञाननिवर्तित्वं ज्ञानप्रागभावे वर्तते एव इति चेत् नियमस्य विवक्षितत्वात् प्रतीयमानत्वनियमपूर्वक इत्युक्तम्। सिद्धे शब्दार्थसम्बन्धे इत्यत्र महाभाष्यवाक्यं सिद्धे एव शब्दे अर्थे तयोः सम्बन्धे च सिद्धे एव नियमः विवक्षितः। परन्तु नियमवाचकं पदं किमपि नास्ति, सर्वं वाक्यं सावधानमिति न्यायः अत्रैव उच्यते। अभक्षः वायुभक्षः इति उच्यते। वयमपि अभक्षाय भवामः। अत्र वायुः अस्माकं जलम् अस्माकं आस्ते न गच्छति वा, वायुः न गच्छति वा, वयमपि अभक्षाः, वयमपि वायुभक्षः। परन्तु अभक्षः इति प्रयोगः कुत्र वर्तते? यः अपयेव भक्षयति तद्विषये किल, तद्वत् अत्रापि नियमः विवक्षितः इति। अनन्तरं प्रश्नः क्रियते, रज्जुसर्पः अस्माकं लक्ष्यः, वस्तुतः रज्जुः अनेन भूविदलनम् इति ज्ञातम्। यथावस्थितवस्तुज्ञानं निवर्तितो नास्ति तत्र। रज्जौ सर्पज्ञानं जातम्। अयं सर्पः भूविदलनज्ञानेन गतः। इदं नायं सर्पः भूविदलनं भाषायां द्राविडभाषायां वेडिपु इति उच्यते। तदेव इदं तु यथावस्थितज्ञानं नास्ति, तेनापि निवर्त्यते किल इति चेत् तत्र उच्यते यथावस्थितवस्तुज्ञाननिवृत्तियोग्यत्वम् अस्ति किल। इदानीं तु यथावस्थितवस्तुज्ञाननिवृत्तिर्मास्तु, यथावस्थितवस्तुज्ञाननिवृत्तियोग्यता वर्तते। इतः परं पुनः पृच्छति, सर्पभ्रमजनिते रज्जुधीनिवर्त्ये भये अतिव्याप्तिः। प्रथमतः सर्पभ्रमो जातः, नायं सर्पः रज्जुरेषा इति यथावस्थितवस्तुज्ञानं जातम्। भयमपि पूर्वमस्ति, भयं प्रतीयमानमपि अस्ति, भयं निवृत्तं, भयं तु यथार्थं किल, भयं तु सत्यं किल, तत्र अतिव्याप्तिर्भवति। प्रतीयमानत्वपूर्वक यथावस्थितवस्तुज्ञाननिवर्तित्वं रज्जुसर्पे इव रज्जुसर्पज्ञानजनिते भयेपि अस्ति चेत् तत्र वदति, तत्र रज्जुज्ञाननिवर्त्यत्वं भये नास्ति, रज्जुज्ञाननिवर्त्यत्वं भये नास्ति। भयं तु क्षणद्वयं वा किञ्चित् कालं तिष्ठति, स्वयमेव अपैति, पुनः भयं नागच्छति।
कुतः इत्येतत् सर्पज्ञानं गतं रज्जुज्ञाने जाते तदनन्तरं सर्पज्ञानं गतमिति हेतोः भयं नायाति पुनः भयस्य उत्पत्तिर्नास्ति भयस्य नाशः रज्जुज्ञानेन न क्रियते अतः तत्र नातिव्याप्तिः अत्र प्रतीयमानत्व इत्यनेन असद्व्यावृत्तिः कृता असत्तु न प्रतीयते यथावस्थितवस्तुज्ञाननिवर्त्यत्वम् इत्यनेन असद्व्यावृत्तिः कृता एवञ्च ससद्वैलक्षण्यं फलितम् इति दोषवशाद्धि तत्र तत्कल्पनम् दोषवशात् हि तत्र ब्रह्मणि तत्कल्पनम् तत्र असत्यस्य मिथ्याभूतस्य पदार्थस्य कल्पना क्रियते दोषवशात् हि तत्र शुक्तौ रजतस्य कल्पना क्रियते इति एवं चिन्मात्र उपनिषि परे ब्रह्मणि दोष परिकल्पितमिदं देवतिर्यं मनुष्यस्थावरादिभेदं सर्वं जगत् यथावस्थित ब्रह्मस्वरूप अवबोध बाध्यं मिथ्यारूपम् इदं सर्वम् एवम् इत्युक्तं रज्जु सर्पे यथा वा समन्वयः कृतः तद्वत् इदं सर्वमपि ब्रह्मणि परिकल्पितमेव दोषपरिकल्पितमिति दोषः कः इति चेत् स्वरूपतिरोधान विविध विचित्र विक्षेपकरी सदस अनिर्वचनीय अनादि अविद्या दोषः सदसद्भिन्न सदि इति वा असदि इति वा निर्वक्तुम् अशक्या इयम् स्वरूपतिरोधान विविध विचित्र विक्षेपकरी स्वरूपतिरोधानं करोति अनन्तरं विविध विचित्र विक्षेपं करोति विक्षेपः नाम तत्र सृष्टिः तत्र विविधभ्रान्तिः विक्षेपशब्देन उच्यते स्वरूपतिरोधान विविध विचित्र विक्षेपकरी सदसद अनिर्वचनीय अनाद्यविद्या अनृतेन हि प्रत्यूढाः इति अनृतेन ऋतं ब्रह्म तद्भिन्नम् अनृतम् अविद्यया प्रत्यूढा प्रतीपं नीताः इति अत्र ऊढाः इति अस्ति किल बहुवचनम् अदितिपाषाण प्रमुक्तु इत्यत्र पाषाण इति बहुत्वम् इति यथा न विवक्षितं तद्वत् अत्रापि अविवक्षितम् यतः ब्रह्म एकमेव तद् ब्रह्म अविद्यया प्रतीपं नीतं प्रत्यूढाः बहुवचनं कथम् तेषां सत्यानां सताम् अनृतम् अपिधानम् तेषां सत्यानां सताम् तत्र तेषां सत्यानां सताम् अनृत अभिधानम् अत्रापि बहुवचनमस्ति सत्यानां सर्वेषां सत्यानां सताम् अनृतम् अभिधानम् सत्यपदार्थस्य ब्रह्मणः अनृतम् अविद्या अपिधानम् पिधानं भवति अभिधानम् इत्यत्र वष्टि बाहुः बादरी अल्लोपम् अवाप्यो इति सूत्रं वा वष्टि भागुरिः अल्लोपम् बादरिः नास्ति भागुरिः अल्लोपम् इत्युच्यते अतः अभिधानम् इत्यत्र पिधानम् इति भवितुमर्हति अत्र अभिधानम् इत्येव श्रुतिः वदति नासदासीत् न असदासीत् नो सदासीत् तदानीं तम आसीत् तमसा गूढम् अग्रे प्रकेतम् अग्रे प्रकेतम् इत्यनेन ब्रह्म उच्यते तत् तमसा गूढम् तिरोहितम् आसीत् इन्द्रो मायाभिः पुरुरूपयीयते मायान्तु प्रकृतिं विद्यात् मायिनन्तु महेश्वरं स्पष्टमस्ति माया प्रकृतिः भवति प्रकृतिर्नाम सा अनादिः इत्यर्थः तेषां मते अस्माकं मते तु प्रकृतिः माया शब्देन उच्यते इन्द्रो मायाभिः पुरुरूपयीयते मायाभिः इति बहुवचनम् एकैव माया मायाभिः इत्यत्र बहुवचनमपि अत्र विवक्षितम् यदि विवक्ष्यते तर्हि शक्तिभेदेन शक्तिबहुत्वं विक्षेपकशक्तयः बह्व्यः सन्ति
शक्तीनां बहुत्वं मनसि निधाय अभिप्रेत्य इन्द्रः नाम ब्रह्म मायाभिः पुरुरूपय्यते। पुरुरूप नाम विस्तृतरूपः, विस्तृताकारं भवति ब्रह्म। मम माया दुरत्यया अनादि मायया सुप्तः यदा जीव प्रबुध्यते। माण्डूक्यकारिका गौडपादकारिका इयं श्रुतिः नास्ति, गौडपादकारिका इयं कारिका किमर्थम् अत्र उपात्ता इति भाष्यकृता तद् तेषां मतस्य अनुवादकाले उपादीयते। कैश्चित् एवम् उच्यते अनादिमाया सुप्तः इति वाक्यं तत्र विशिष्टाद्वैतभाष्ये श्रुतित्वेन उपात्तं वर्तते। इदं तु गौडपादकारे वाक्यमस्ति इति। तत्तु गौडपादकारिका इयम् इति भाष्यकारेण सर्वज्ञेन सर्वथा ज्ञातमेव। अद्वैतिनाम् अयं ग्रन्थः वर्तते इति कृत्वा तेषाम् इदं प्रमाणं वर्तते इति कृत्वा तत् उपात्तमस्ति। इदं वाक्यम् अग्रेपि आगच्छति, तत्रापि भवद्भिः उपात्तं वाक्यं भवताम् अनुकूलं न भवति इत्येव कथ्यते। तत्र समते इदं प्रमाणं भवति इति अभिप्रायः तत्र नास्ति। अनादिमायया सुप्तः यदा जीवः प्रबुध्यते इत्यादिभिः निर्विशेषचिन्मात्रं ब्रह्मैव अनादि अविद्यया सादा सद अनिर्वचनीया तिरोहितस्वरूपं स्वगतनानात्वं पश्यति। स्वगतनानात्वं पश्यति तेन विक्षेपः उक्तः। विक्षेपो नाम भिन्न धर्म प्रकारक भ्रान्तिः। अद्वैतमतं सुलभं गृहीतुं। भ्रान्तिः इत्युक्त्वा सर्वम् आगच्छति। यदि किञ्चित् वस्तु तत्त्वतः अस्ति तत्र उपपादनम् अपेक्षते। सर्वं भ्रान्तिविषयः यथोक्तम्। इदानीम् एतादृश अविद्याविषये श्रीविष्णुपुराणमपि आनयति। ज्ञानस्वरूपो भगवान् इतोऽसौ अशेषमूर्तिर्न च वस्तुरूपः न च वस्तुभूतः तदा ततो हि शैलाब्धिधरादिभेदान् जानीहि विज्ञान विजृम्भितानि। ज्ञानस्वरूपो भगवान् यतः असौ अशेषमूर्ति न तु वस्तुभूतः, ततः वस्तुभूतः न भवति। जानीहि विज्ञान विजृम्भितानि। विज्ञानशब्देन अविद्या उच्यते। विज्ञायते अनेन, ज्ञायते अनेन इति व्युत्पत्त्या, विविधं ज्ञायते अनेन इति व्युत्पत्त्या अत्र अविद्या उच्यते। यदा तु शुद्धं निजरूपी सर्व कर्मक्षये ज्ञानम् अपास्तदोषं यदा तावत् शुद्धम् अविद्यारहितं निजरूपी भेददर्शनरहितं तत् सर्वकर्मक्षये अपास्तरागादिदोषम् अपास्तदोषं तदा हि संकल्पतरो फलानि जानी भवन्ति। तदा संकल्पतरोः फलानि तत्र समन्तात् कल्प्यते अनेन इति संकल्पः अविद्या। संकल्पतरो फलानि भवन्ति। नो वस्तुषु वस्तुभेदाः। वस्तुषु धर्मीभूतेषु पदार्थेषु वस्तुभेदाः आकारभेदाः न भवन्ति। संकल्पतरोः संकल्पाज्ञतरोः तत्र फलानि भवन्ति। निजरूपी सर्वकर्मक्षये ज्ञानम् अपास्तदोषं भवति। अपास्तरागादिदोषं तदानीं संकल्पतरोः अविद्यायाः फलानि नो भवन्ति। अविद्या फलानि तदानीं न भवन्ति इत्यर्थः। तस्मान्न विज्ञानमृतेऽस्ति किञ्चित् क्वचित् कदाचित् द्विजवस्तु जातम्। विज्ञानमेकं निजकर्मभेद विभिन्नचित्तैर्बहुधाभ्युपेतम्। अस्य अर्थः ज्ञायते किल। अत्र विज्ञानशब्देन आत्मा उच्यते। तस्मात् न विज्ञानं ऋते किञ्चित् अस्ति नास्ति। क्वचित् कदाचित् द्विजवस्तुजातं विज्ञानमृते किञ्चित् नास्ति। विज्ञानमेकं निजकर्मभेद विभिन्नचित्तैः बहुधा अभ्युपेतम्। विज्ञानमेकमेव निजकर्मभेद विभिन्नचित्तैः विज्ञानमेव बहुधा उपेतम्। विज्ञानमेव बहुधा सर्वे ब्रह्मैव बहुधा दृश्यते।
ज्ञानं विशुद्धं विमलं विशोकम् अशेष लोभादि निरस्त संगम ज्ञानं विशुद्धं विमलं विशोकम् अशेष लोभादि निरस्त संगम तत्र विशुद्धम् तत्र दोषरहितं विमलम् इत्यस्ति विशुद्धम् इत्यनेन दोषरहितत्वम् उच्यते विमलम् इत्यनेन किम् उच्यते तत्फलरहितं विशोकं दुःखरहितं अशेष लोभादि निरस्त संग लोभादि दोषरहितं उपवादयति एकं सत् एकं सदा एकं परमः परेश स वासुदेवः न यतः अन्यदस्ति तदपेक्षया अन्यः कोऽपि नास्ति सद्भाव एवं भवता मयोक्तः ज्ञानं यथा सत्यम् असत्यमन्यत् मया भवतः एवं सद्भावः उक्तः वस्तुस्थितिः उक्ता ज्ञानं सत्यम् अन्यत् सर्वम् असत्यम् अन्यत् सर्वम् असत्यम् एतत्तु यत् संव्यवहारभूतम् एतत् यत् संव्यवहारभूतं वर्तते संव्यवहारभूतम् इत्यस्य अर्थः समन्ताद्व्यवहारविषयीभूतम् तत्रापि च उक्तं भुवन आश्रितं चेत् तत्र व्याख्यानं कृतं यत् एतद् भुवनाश्रितं भुवनेन अधिष्ठानतया आश्रितं ज्ञानं समन्ताद्व्यवहारविषयीभूतं यद् वर्तते तत्रापि कारणम् अविद्या तत्र भुवनाश्रितं संव्यवहारभूतं भुवनेन अधिष्ठानतया आश्रितं यत् ज्ञानं नाम भुवनेन प्रकारभूतेन विशेषतया आश्रितं यत् ज्ञानमस्ति तदपि तत्रापि तद् कदा भवति यदा मोक्षदशा मोक्षः भवति तदानीं ये जगत्प्रकारकव्यवहारविशेष्यत्वं वा जगत्प्रकारक ज्ञानविशेष्यत्वं भ्रमविशेष्यत्वं वा वर्तते वा न भवति किल तत्र कारणम् अविद्या तत्रापि च उक्तं कारणम् अविद्या कारणम् अविद्या अस्याश्च अविद्यायाः निर्विशेषजन्मात्र ब्रह्मात्मैकत्व विज्ञान निवृत्तिं वदन्ति न पुनः मृत्यवे तदेकं पश्यति एतावत्